पदे राम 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 श्री राम नाम संकीर्तन की जय। गोविंदा जीवन अस्मरण गोविंदा गोविंदा जय जानिकांत स्मरण जय जय राम राम हर नम पार्वती पदे हर महादेव सिद्धिविनायक स्वामी की जय। आंजनेय स्वामी की जय। सदगुरु महाराज की जय। साधु की जय। இப்போ வந்து ஸ்ரீமத் பாகவதத்துல 12வது ஸ்கந்தம் பாராயணம் பண்ணோம். 11வது ஸ்கந்தத்தோட பூர்த்தி பண்ணிருக்கோம். 31 அத்தியாயம் 11வது ஸ்கந்தத்துல 31 அத்தியாயம் பாராயணம் பண்ணியாச்சு. இப்போ 12வது ஸ்கந்தத்துல முதல் அத்தியாயம் பாராயணம் பண்ணலாம். ஓம் நமோ பகவதே வாசுதேவாய ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீமத் பாகவத மகாபுராணம் 12 ஸ்கந்தः अथ प्रथमोऽध्यायः। राजोवाच स्वधामानुगते कृष्णे यदुवंश विभूषणे हास्यवंश भुवन् वृद्ध्यां यदत् आचक्ष्प मे मुने। श्रीशुकोवाच यो अन्त्य परञ्च यो नामः भाव्य बहत्तदो नृपः तस्यामात्यस्तु सनुवः हत्वः स्वामिनम् आत्मजं प्रत्युत संख्यम राजानम कर्ता यत् पालकस्ततः विशाखयूपस्तत्पुत्रो पवितः राजकस्ततः नन्दिवर्तनस्तत्पुत्रः पंचप्रत्यतना इमेः अष्टत्रिंशोत्तरशतं वक्ष्यन्ते पृथिवीं तवः ससनागस्ततः भाव्यः काकवर्णस्तु तत्सुतः क्षेमधर्मान् तस्य सुतः क्षेत्रक्षः क्षेमधर्मजः विदिसार सुतस्याजातश्चतुर्भविष्यति दर्पगस्तत्सुतः भावी दर्पगस्त्याजेयः स्पृतः अन्तिवर्तन आजेयो महानन्देः सुतस्ततः शशनाखः तस्य वेदे षट्युत्तरशतत्रयम् समाभोक्ष्यन्ते पृथिवीं गुरुश्रेष्ठ खलु नृपः महानन्दे सुतः राजन् सूत्रिकल्पोद्भवो बलि महापद्मपतिः कश्चिन्नन्तः शत्रुविनाशकृत् तदहो नृपः प्रविश्यन्ते सूत्रप्रायस्त्वदार्मिकाः स एकशत्रं पृथिवीम् अनुल्लङ्घितो शासनः शासिष्यति महापद्मः तृतीयेव भार्गवः तस्य षष्ठ भविष्यन्ति सुमाल्य प्रमुखः सुतः ये इमाम भक्ष्यन्ति महिं राजानस्म शतं समः नवनन्तान् त्वजकश्चिन् प्रपन्नान् उत्तरिष्यति देशाम् अभावे जगति मौर्यां भक्ष्यन्ति वै खलु स एव चन्द्रगुप्तमद् वै कुजो राज्य अभिषेक्ष्यति तत्सुतः वारिसारस्तु तदच्च अशोकवर्तनः सुयशा भविता तस्य सङ्गतः सुयशस्सुतः सारिसुगस् ततस्तस्य सोमशर्मा भविष्यति सदन्वा ततस्तस्य भविता तत् बृहद्रथः मौर्यहेदे दशध्रुवा 37 समाभक्ष्यन्ते पृथिवीं कलुः गुरुकुलोत्पः आत्मा बृहद्रथं मौर्यं तस्य सेनापतिः कलुः पुष्पमित्रस्य सुङ्गह्वः स्वयं राज्यं करिष्यति अग्निमित्रस्ततस्तस्मात् सुज्येष्ठो आदाय भविष्यति वसुमित्रः भद्रकस्य पुलिन्तः पविता ततः ततो कोशः सुतस्तस्मात् वज्रमित्रो भविष्यति ततो बाहवदस्तस्मात् देवबुद्धिरिदुश्रुतः शुङ्गादशैदे भक्ष्यन्ते भूमिं वर्षशताधिकम् अध नियम भूमिर्यास्यत्य अल्पगुणान् नृप शुङ्गं हत्वा देवबुद्धिं कन्वो अमात्यस्तु कामिनं स्वयं करिष्यति राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रस्तस्य नारायणसुतः नारायणस्य भविता सुशर्मा नाम विश्रुतः खान्वायना इमे भूमिं चत्वारिंशच्च पञ्च च साधनित्रेणि भक्ष्यन्ति वर्षाणां च खलु युगे हत्वा खान्वन् सुशर्माणं तत्प्रत्यो वृषलौ बलि भक्ष्यत्यन्तर्जातीय कञ्चित् कालम् असत्तमः कृष्णनामाद तत्पदः भवितः पृथिवीपतिः। श्रीशान्तकर्णसर्पत्रः पौर्णमासस्तु तत्सुतः लम्बोदरस्तु तत्पुत्रस्तस्मात् चिपलको नृपः मेघस्पादिश्च
चिबिलगत अडमानस्तु तस्य च अनिष्टकर्मः हाडयस तलगस्तस्य चात्पदः पुरुषवीरस तत्पुत्रस्ततः राजा सुनन्तनः चघोरो हुवः यतः शिवस्वादिरदिन्तवः तस्याभिः कौमुदीपुत्रः परिमाणभविता ततः वेदसरः शिवस्कन्दो यज्ञश्रेष्ठत्सुतस्ततः व्यजयस्य तत्सुतः भाग्यस्य चन्द्रविज्ञः स सलोमदिः एते सन्नन्तपतयश्चात्पर्याप्त सदानि च षट्पञ्चाशश्च प्रतिबिं वक्ष्यन्ति गुरुनन्तरः सप्तापीरः आवृत्या दशगर्भति कर्तपिना नृपः कङ्गः चोडशपुबालः भविष्यन्त्य अधिबलोलभः अतोष्टौ यवनः भाग्यस्य चतुर्दश दुरुष्कगाः वोयदश कुरुण्डाश्च पौना एकादशैव एते वक्ष्यन्ति प्रतिबिं दशवर्ष सदानि च नवाधिकानं च नवतिम मौना एकादश क्षितिं वक्ष्यन्त्यब्द सदान्यङ्गं त्रीणि दैः संस्कृते ततः किलिकिलायां पुण्ड्रपतिः बोधनं अतः पङ्गिरः शिशुनन्दश्च तत्पदः यशोनन्दिः ये प्रभिरगः इत्येतत् वै वर्षशतं भविष्यन्त्यधिकानि षट् तेषामथयो दशसुता प्रविदारश्च बाह्लिकाः पुष्पमित्रः राजन्यः दुर्मित्र अस्य तदेव च एककालः हिमे भूमः सन्दन्त्रा शब्दन्त्राः शब्दकौशलः विदुरपतिः भाग्यः निषादस्तत एभिः आखदानं तु प्रविदः विश्वस्मोज्जिः परञ्जयः करिष्यत्यपरः वर्णन पुलिन्दयतुमत्रगाने प्रजा ब्रह्मभूयिष्ठः स्थापयिष्यति दुर्मतिः विद्यवर्णशत्रुमुत्सद्यः पद्मपत्यं सवै पुरिः अनुगङ्गामप्रयागं सौगुप्तं भक्षति मेदिनीं सौराष्ट्रवाण्याभिराश्च सूर अर्पुतमालवः प्रात्यर्थः भविष्यन्ति सूत्रपाजा जनाधिपः सिन्धुस्थलं चन्द्रभागं कौन्तिं काश्मीरमण्डलं भक्षन्ति सूत्रपात्यात्य म्लेच्छ ब्रह्मवर्चसः तुल्यकालः इमे राजन् म्लेच्छ प्रायश्च भूप्रतः एते आत्मान्तरपरः फल्कुदस्ते प्रपञ्चभः स्त्रीबालकोत्कजक्नाश्च परदारधनात्रुतः उदितास्न् तमितप्रायाम् अल्पसत्त्वाल्पकायुषः असंस्कृतः क्रियाहीनः राजसः तमसः आवृतः प्रजास्तः पक्षयिष्यन्ति म्लेच्छः राजन्यरूपिणः तन्नातस्ते जनपदस्तच्चीलाचारबाधिनः अन्युञ्जतः जाजपश्च शयं यास्यन्ति पीडितः इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां पादशस्कन्धे प्रथमाध्यायः श्रीहरिमसंस्मरणः गोपिकाजनस्मरणगोविन्द जय जनकादस्मरण जय जय राम राम आदत्तद्वितीयाध्यायः श्रीशुवाच ततश्चाणितरमकर्मः सत्यं शौचं समातयः कारणपरिणः राजने नङ्क्ष्यन्त्य आयुर्बलं स्मृतिः वित्तमेव खलु दृढम जन्माचार गुणोदयः धर्मन्यायव्यवस्थायां कारणं बलमेव हि ताम्बुद्धि अभिरुचिर्हेतुर्मायैव व्यावहारिकः स्थित्वः पुंस्तेच्छः यदि प्रत्यः गोत्रमेव हि लिङ्गमेव आश्माख्यादौ अन्योन्यापत्तिकारणम् आवृत्त्यः न्यायदौर्बल्यं पाण्डित्यः च बलम्बचः अनात्यैदौ असातत्वे साधत्वे तम्बयेव तु श्रीकरः एव तत्पाहे स्नानमेव साधनं सूर्यवाद्यजनं दीर्घं लावण्यकेशतारणम् उदरम्बरः सत्तः सत्यत्वे दाष्ट्यमेव हि दाक्षं कुटुम्बवर्णम् अर्थे धर्मसेवनम् एवं प्रजाभिर्दुष्टाभिरागिर्न श्रीमण्डले ब्रह्मवित् शत्रुसूत्राणां यो बलि अविदाण्डवः प्रजाहेतुलब्धिः राजन्यनिग्रणेन तस्य धर्मभिः आचिन्नधारद्रविणा या सन्ति गिरिकारणं सागमूलामिषौत्रं फलपुष्पाष्टिभोजनः अनावृष्टिः विनङ्क्षन्ति दुर्भिक्षकार्यपीडितः शीतवादादपप्रावृत्ते हिमे अन्योन्यतप्रजाः शत्रुव्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तयः 30 वर्षाणि परमायुः खलु दृढम् श्रीयमाणेषु देहेषु देहिनं खलितोषधः वर्णाश्रमपदां धर्मे नष्टे वेदपतिं दृढम् पाखण्डप्रचुरेः धर्मे दस्य प्रायेषु जाजसु चौर्यान्तर्वृता हिंसानाम् अनावृत्तिषु वैन्द्रशो सूत्रप्रायेषु वर्षेषु छायाप्रायासु देनुषु गृहे प्रायेषु आश्रमेषु यौनप्रायेषु बन्धुषु
अणुप्रायस् औषधीषु समीप्रायेषु ताष्णुषु विद्युत्प्रायेषु गुपेगेषु शून्यप्रायेषु सत्मसु एतं खलः अदप्राये जनेतः करधर्मिणी धर्मत्राणाय सत्पुरुषः भगवान् अवतरिष्यति चराचर गुरुर्विष्णुः ईश्वरस्य अखिलात्मनः धर्मेण धर्मत्राणाय साधनं जन्म कर्मापनुत्ये संबलक्राम मुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुः सह कल्किः प्रादुर्भविष्यति अस्मासुगमारुह्यः देवदत्तं जगत्पतिः आसना साधु दमनम् अष्टैश्वर्यं गुणान्वितः विचरन्नासुना शून्यं हयना प्रतिमुत्य मच्युतिः त्रिपलिङ्गच्छन्दः दर्शनकोडिशो निहलस्यतिः अदुदेशम भविष्यन्ति मनांसि विशतानि वै वासुदेव अङ्कराहाति पुण्यखन्दानिल स्पृशाम पौरजानं पदान बहिः अदेशाहि अखिलदस्युषु देशं प्रजापसत्कश्चः स्तविष्टः सम्भविष्यतिः वासुदेवे भगवती सत्त्वमूर्तो हृदयस्थितिः यदा पतिर्न भगवान् कल्किधर्मपतिर्हरिः कथं भविष्यति ततः प्रजासूदिश्च सात्विके यदा छन्दस्य सुजश्च ततः देश्य बृहस्पति एकरासो समेष्यन्ति तदा भवति तत्कृतं यो अदितः वर्तमान ये भविष्यन्ति च पार्थ्यवः देते उत्ते सतः प्रोक्ता वंशीय सोमसो देहो आरभ्य भवतो जन्मः यावनन्दाभिषेचनम् एतत् वर्षसहस्रं शतं पञ्चदशोत्तरं सप्तऋषीणां तो ययो पूर्वः दृश्यते उदितौ दिवि अयस्तमत्य नक्षत्रं दृश्यते यत् समं दिशि देनैत ऋषिः भक्तः दृष्टन्ते आप्तसदं नृणाम देत्यतीयतुजा कालः अर्जुनः चाश्विता मका कृष्णभगवद्भानुः कृष्णाख्या असौ दिवङ्गतः तदा विशत् कलिर्लोकं पापेत् रमते जनः यावत्सः पादपद्माप्यं कृष्णन्नास्ते रमापतिः तावत् कलिर्बहिः प्रतिभं हराक्रान्तं न चासगत् यदा देवस्य शब्दः महासु विचरन्ति हि ततः प्रवृत्तस्तु कलिर्द्वादशाप्त शतात्मकः यदा महाप्यो यास्यन्ति पूर्वाषाढां महर्षयः तदानन्तरं प्रप्रत्यश कलिर्वृत्तिं गमिष्यति यस्मिन् कृष्णदिवं यादस्तस्मिन्नेव तदा हनि परिबन्नम कलियुगं यदि प्राहुपराविदः दिव्याप्तानां सहस्रान्ते चतुर्थे तु पुनः कृतं भविष्यति यदा नृणं मनः आत्मप्रकाशकम् इत्येषमानुभवत्वं स यतः साङ्ख्यायते भविः ततः विश्रुत्र विप्रणमतस्तः स्नेयो युगे युगे एतेषां नाम लिङ्कानां पुरुषाणां महात्मनां तदा मात्राविशिष्टानां कीर्तिदेव स्थिता भविः देवाभिः सन्तनुर्प्राद मरुचक्ष्वाकुवंशजः कलापक्राम आसादे महायोगबलान्वितः ताविहैत्य कलिरन्ते वासुदेवानुशिक्षितः वर्णाश्रमयुधं धर्मं भवत् पदयिष्यतः कृतं त्वेदः त्वापरं च कलिच्छेदे चतुर्विक्रम अनेन क्रमयोगेन भुविः प्राणिषु वर्तते राजन्येदः मया प्रोक्त नरदेवास्तदा परे भूम ममत्वं कृत्वान्ते हित्वेमं नितनं गताः कृमिवेट्टभस्मसंख्यान्ते राजनाम्नो अभि यस्किञ्च बोधतत्कथे स्वात्तम किं वेद निरयो यतः कथं सेयम् अहण्टा बहु पूर्वमे पुरुषेतरः मत्पुत्रस्य च पौत्रस्य मत्पूर्वः वंशजस्य वा तेजो अवर्णमयं कायं गृहीत्वा आत्मदया बुधाः महिं समतयः महिं ममतयः चोभौ हित्वान्ते अदर्शनं कदः ये भूपतिः राजन् पुञ्चन्ते भूमोजसा कालनिधे कदा सर्वे कदा मात्रः कदासु च श्रीहरे नमः शंसमः गोपिका गोविन्द गोविन्द अथ तृतीयोऽध्यायः श्रीशुभवाच दृष्ट्वा आत्मनि जय जय यक्राणं नृपान् हसदीर्बोर्यम् अहो मा विजिगीषन्ते मृत्युगडनः नृपाः कामयेष नरेन्द्राणां मोहस्यात् विदुषामभिः येनः पेणोपमे ये पिण्डे ये अधिविश्रम्पिता नृपः पूर्वं निर्जित्य षड्वर्गं जयश्यामः राजमन्त्रिणः ततः सचिव गौरप्तं कालीन्द्राणस्य खण्डकान् एवं क्रमेण जयश्यामः पृथ्वीं सागरमेखलाम् इत्याशापत्तहृदयः न पश्यन्त्यन्तिके अन्तकं समुद्राभरणं यत्त्वा मां विशन्ति अब्धिमोजसा यदेन मुक्ति आत्मजये फलं यां विशश्चैव मनवस्तत्सुताश्च पुरुत्रः कदा यदा कथं युद्धे तां मां जयष्यन्त्यापत्तयः मत्कृते पितृपुत्राणां प्रार्थनां चाप्यग्रह जायते सदां राज्ये ममदापत्तचेतसाम्
ममैवेयं महिं कृष्णः नरेः मूढयति वादिनः स्मर्तमाणा विदोक्तन्ते म्रियन्ते मत्कृतेऽन्तवः कृतः पूर्वतव गादिन्नहुषः वरदो अर्जुनः मान्तातः सगरो नामः खड्भङ्गो बन्धुः रघुः तृणबन्धुर्ययादिश्च सर्व्यादिः सन्तनुर्गयः बहिरधः कपलयास्पगत्स्थो नैषधोऽन्तवः हिरण्यकशिपुर्पुत्रो रावणो लोकरावणः नमचे सम्परः भौमो हिरण्यक्षतार्गः अन्यच्च बहवो दैत्या राजनये महेश्वरः सर्वे सर्वविदः सुरः सर्वे सर्वजितो अजितः ममदाम मत्यवर्तन्ते कृत्वा चेन्मत्यधर्मिणः कदावशेषकारण कदा विभुः कदा इमास्ते करितः महीयसं विदाय लोकेषु यश परेषां विज्ञानवैराग्य विवक्षया विभवश विभूतिर्न तु पारमार्थ्यम् यस्तुत्तमश्लोक गुणानुपादः सङ्गीयते अभीक्ष्णम् अमङ्गलक्ष्णः तमेव नित्यं शृणुयात् अभीक्ष्णम् कृष्णे अमलमं भक्तिमभीप्समाणः राजवाच केन वायन बहवन् कलिर्दोषान् खलौ जनः विधिमन्यन्तु अवचितां स तन्मे ब्रूहि यदा मुने युगानिः युगधर्मांश्च मानं प्रलयकल्पयोः कालस्य सर्वस्य गतिं विष्णुर्महात्मनः शिशुवाच कृते प्रवर्तते तस्मश्चतुष्पात् तज्जनैन्द्रः सत्यं दया तपो दानविधिपातः विवन्द्रवः सन्तुष्टः करुणामयित्वा शान्तस्थितिक्षवः आत्मनामः समत्रश प्रायशः क्षमणां जनः यदयं धर्मपादलमन्तर्यां सह हेयते जनैः अधर्मपादे अन्तुत हिंसा सन्तोष विग्रहे ततः क्रियादपोनिष्ठः आदिहिंसा न लम्पडः त्रैवर्गिक स्त्रीवृत्तः वर्णः ब्रह्मोत्तरान्धवः नवसत्यतया दानेष्वर्थं हसति पापरे हिंसा दृष्ट्यान्तत देशेन धर्मस्य अधर्मरक्षणे यशस्विनः महाशाखः स्वाध्याय अध्ययने तदाह आद्यकुटुम्बिनः दृष्टा वर्णः शत्रविद्युजतरः खलुदः धर्महेद नाम दुर्यांश अधर्महेदुभिः हेदमानः श्रीयमानः ह्यन्ते स्व अभिवनक्ष्यति तस्मिन् लुप्ता उत्तराचारः निर्दयः शुष्कपैरिणः दर्भकः भूरिदर्शाश्च श्रोत्रदाश्चोत्तरा पृचः सत्त्वनर्यस्तमेधिः दृश्यन्ते पुरुषे गुणाः कालसञ्जोदितास्ते वै परिवर्तन्त आत्मनिः प्रभवन्ते यदा तद्वः मनोबुद्धीन्द्रियाणि च तदा तदेकं विद्यज्ञाने तपसि यदृशः यतः धर्मार्थकामेषु भक्तिर्भवति देहि नाम तदा त्रेता रजर्वृत्तिरितिः जानीहि बुद्धिमन् यदा लोभस्त्वसन्तोषो मनः तम्बादमत्सरः कर्मणां च विकाम्यानां पावरः तत्र रजस्तमः यदा मायाधृतं तत्र नेत्रः हिंसा विषादनं सोगमोह भयं तैन्यं च कलिस्तामस स्पदः तस्मशुत्वतृषो मध्यः शत्रुवाक्य महाशनः कामिनः वित्तहीनश्च शैलिन्यश्च स्त्रियो असुधिः दशस्पष्टजनपदः देवः पाखण्ड दूषितः राजानश्च प्रजापक्षः शिष्णोत्तर पराचजः अपराधः अवरदावडव असौ च भिक्षवश्च कुटुम्बिनः तपस्विनः ग्रामवासन्यासिनो अत्यर्थलोलुभः तस्वकाया महाहार सूर्यपत्या गदखरिः खड्गपाशिन्य चौर्यं मायोरु साहसाः पणयिष्यन्ति वैक्षुतः हिडादः घोरकारिणः अनापत्यभिसमांसन्ते मात्रां साधु जुगुप्सिताम पदिं त्यक्षन्ते नित्रव्यं प्रत्या अप्यखिलोत्तमं प्रत्यं विभिन्नपदयः कौलं काश्चापयस्पिनी पितृप्रातसोत्यादीन् हेतवः सौहृदः नानान् दृश्याल अलसम्पादा तेन खलो नरः सत्रः प्रतिगृहीष्यन्ति तव वेषोपजीविनः धर्मं वक्ष्यन्ति अधर्मज्ञा आदिर्ह्योत्तम आसनं नित्यमुत्मक्तमनसो दुर्भिक्षकर्षिताः निरन्यः भूतले राजन् अनावृष्टि वयादुराः वासम् अन्नपानशयन व्यवाय स्नानभूषणः हिनः पिशाच सन्दर्शः भविष्यन्ति खलो प्रजः खलः काहिनिके अप्यते प्रकृत्य त्यक्तसौहृदः त्यक्षन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वगानभिः न रक्षिष्यन्ति मर्जः स्थविरः पितरापि पुत्रान् सर्वात्मकुशलान् तत्र शिष्णोदरम्बराः खलु नः राजन् जगतां परं कुरुः त्रिलोकनाथान्नद पादपङ्कजम् सायनमध्यः भगवन्तमच्युतम् व्यक्षन्ति पाखण्ड विभिन्न यन्नामधेयं म्रियमाण हादुः पदत् स्खलन् वा विवसो गृणन् पुमान् विमुक्त कर्मार्गल उत्तमं गतिं प्राप्नोति यक्षन्ति तं खलु जनः
पुंसां खलिकृतान् दोषान् द्रव्यते सात्म संभवान् सर्वान् हरति चित्तस्थः भगवान् पुरुषोत्तमः शुद्ध संगीतः इत्यादः भुजस्तातृदो भुजश्च आतृदो अपि वा प्रणाम प्रणोति भगवान् हस्तो जन्मायुधा शुभम यदा हेम्नि स्थितो भक्तिर्दुर्वर्णम खन्ति दादुजम् एवं आत्मगतो विष्णु योगिनम् अशुभाशयम् इत्यादव प्राण निरोधे निरोध मैत्री तीर्थाभिषेक प्रदतान जप्यः नात्यंत शुद्धिं लभते अंतरात्मा यदा हृदिस्ते भगवत्यनन्ते तस्मात् सर्वात्मना राजन् हृदिस्थं कुरु केशवं म्रियमाण अभिहितस्ततो यासि परां करिम म्रियमाणे अवित्ययो भगवान् परमेश्वरः आत्मपापं नयत्यङ्ग सर्वात्मा सर्वसंशयः कले दोष निधे राजन् अस्ति एगो महान् गुणः कले दोष निधे राजन् अस्ति एगो महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् हृदयत् जायुधो विष्णुं त्रयदायं यजतो महे द्वावरे परिचर्यायां खलु तत्हरिकीर्तनात् हृदयत् ध्यायतो विष्णुं त्रयदायं यजतो महे द्वावरे परिचर्यायां खलु तत्हरिकीर्तनात्। श्री हरि नमः शिव शर्मा गोपिका जन गोविंद गोविंद जय जानिकांत स्मरण जय जय राम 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 स्वामी की जय। हर नम पार्वती पदे हर महादेवा राम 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 आंजनेय स्वामी की जय राम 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 जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। अथ चतुर्थ अध्यायः खलु तत् हरि कीर्तनात्। अथ चतुर्थ अध्यायः श्री सुखवाच कालस्ते परमान् वादित् त्रिपरातावधिन्त्रव कलियुगमानं च शृणुः कल्पलयावपि चतुर्युगसहस्रं च ब्रह्मणः धनमुच्यते स कल्पः यत्र वनवस चतुर्दश येषां वधे तदन्ते प्रलयस्तावन् तावान् ब्राह्मिः रात्रिरुदाहृदा त्रयोलोके मे तत्र कल्पन्ते प्रलयाय एष नैमित्तिकः प्रोक्तः प्रलयो प्रयत्र विश्वसुखे सेदे अनन्तासन विश्वम् आत्मसात्कृत्य चात्मपुः ते भरते व्यतिक्रान्ते ब्रह्मणः परमेश्वरः तथा प्रकृतिः सप्तः कल्पन्ते प्रलयाय वै एष प्राकृतिको राजन् प्रलयो यत्र यदि आण्डकोशस्थ सङ्कातो एकादौ उपसादिते पर्जन्य शतवर्षाणि भूमो राजन् न पश्यति तथा निरन्यस्यन्यनम भक्षमाणः सुदातितः स्वयं यास्यन्ति सड़कैः कालीनो पुत्रतः उपजः सामत्र दैहिकं भौमो रासं सामर्थको रविः रश्मिभिः विपदे गोरैः सर्वं नैव विमुञ्चते ततः संवर्तको पत्नीः सङ्घर्षणमुखोत्थितः तखत्यनिलवेकोत्तः शून्यान् विवराणदं प्रवर्जितः समन्तश्च शिखाभिः पक्ष्मिसोजयोः दह्यमानं विपत्यन्तं तप्तगोमय पिण्डवत् ततः प्रशन्तमभवनो शरणम् अधिकम शतम परः सांवर्तको बाधिः गुरुमुखम तदसा अपृतम पदमेह कुलाञ्जङ्गः चित्रवर्णान् अनेकशः शतं वर्षाणि पश्यन्ति नदन्ति रवसस्मरिः तद यहोदकम कृष्णं ब्रह्माण्डविभ्रान्तकरं तदा विमलकान्तगुणं प्रसन्त्याव उदप्लवे कस्तकन्ता तु पृथिवी प्रयत्वाय कल्पते अपमरसमधो तेजस्तः लीयन्ते अतः नीरसः कसते तेजसां प्रभं वायुस्तत्र सीदम ततः पीलीयते चानिले तेजः वायुः कम रसते गुणम सवे विशति कम राजस्य ततश्च नवसो गुणम शब्दं रसते बोधाते नवस्तं मणलीयते राजसस्न्द्रियान् गङ्ग वेदान् देवान् वैकारिको गुणः गुणैः अहङ्कसत्यसाहङ्कारं गुणः सत्पादयश्च तं रसते अव्याकृतं राजन् गुणान् कारणेन चोदितं न तस्य कालावयवेः परिणामात् यो गुणः अनात्यनन्तम् अव्यक्तम् नित्यं कारणम् अव्ययम् न यत्र वाचो न मनोः न सत्त्वं तमो रजो वा महतादयो अमि न प्राणिबुद्धीन्द्रियदेवतः इव न सन्निवेश कलहो लोककल्पः न स्वप्नजागरण च तत् सुषुप्तं न कलम बोरनिलो अग्निरर्थः सुषुप्तवच्छून्य पदप्रदर्क्यं तन्मूलभूतं पदमामनन्ति लयप्राकृतिको ह्यशः पुरुषः अव्यक्तयो यदा शक्तयः सम्प्रणीयन्ते पवशः कालविद्युतः बुद्धीन्द्रियार्थरूपेण ज्ञानं बाधि तदाशयं दृश्यत्वा व्यतिरेकाप्याम् आत्यन्तवत् अवस्तु यत् देवचक्षुषरूपं च ज्योतिषो न पृथक् भवेत् एवं देहि स्वाङ्गानि एवं देहिकानि मात्रश्च न स्युरन्यथा मातृदात् बुद्धचाहरणं सप्तः सुषुप्तिरिति चोच्यते
माया मात्रमिदं राजन्नाणत्वं प्रत्यगात्मनि यतः जडतराव्यम्ने भवन्ति न भवन्ति च ब्रह्मणीदम् तदा विश्वम् उदयाप्ययात् विश्वम् विश्वम् उदय उदयाप्ययात् सत्यं क्षपयः अवयवः व्यक्त सर्वावयव विनामिह विनातेन प्रदीयरण परसेवाङ्गतन्तवः यत् सामान्य विशेषाप्यम् उपलभ्येत सप्रमः अन्योन्य आभासयात् सर्वम् आद्यन्तवत् अवस्तु यत् विकारः ख्यायमाणो अपि प्रत्यगात्मानमन्तरा न निरूप्यः अस्त्यानुरपि स्याच्चेत् सम आत्मवत् न हि सत्यस्य नानत्वम् अविद्वान् यदि मन्यते नानत्वं चतुर्योर्यत् ज्योतिषो वादयोरिव तदा शरण्यं बहुधा समीयते ऋभिः क्रियाभिर्व्यवहारवत्मसु एवं वचोभिर्बहवन् अदौषधः व्याख्यायते लौकिक वैदिक जनैः यदा गणः यर्कप्रभुवो अर्कदर्शितो हर्कांसभूतस्य च चक्षुषस्तमः एवं तहं ब्रह्मगुणसदीक्षितो ब्रह्मं सरस्त्यात्मन आत्मबन्धः गणो यदार्कप्रभोः विधिर्यदेः चक्षु स्वरूपम् रविमीक्षते ततः यदः अहङ्कारः उपाधिरात्मनो जिज्ञासया नश्यति न क्षणस्मरेत् यदेव मेदेन विवेकहेतुना माया मया अहङ्करण आत्मपत्तनम् चित्वा चिदात्मानुभवो अवतिष्ठते तमः आत्यन्तिकमङ्ग सम्प्लवम् नित्यतः सर्वबोधनं ब्रह्मादिनं परन्तपः उत्पत्तिप्रलयावेगे सुस्मज्ञा सम्प्रचक्षते कालस्वद जैवेनाशु हर्यमाणस्य नित्यतः परिणामिनाम् अवस्थास्तं जन्मप्रलयहेतवः अनात्यन्तवदानेनः कालेनेस्परमूर्तिनः अवस्था नैव दृश्यन्ते वियदि ज्योतिषामिव नित्यनैमित्तिकश्चैव तदा प्राकृतिको लयः आत्यन्तिकश्च कथितः कालस्य कथितत्वशील यदः कुलश्रेष्ठजगत्पिताद् नारायणस्याखिल सत्त्वदाम्नः लीलाकदास्ते कथितः समासदः कात्स्येन नाज्यो अप्यभिदादुमीशः संसारसिन्धुमदिन्दुस्तरम् उत्तिदृष्टो नान्यप्लव भगवतपुरुषोत्तमस्य लीलाकथारसन्निषेवनम् अन्तरेण पुंसो भवेत् विविधदुःखदवार्तितस्य पुराणसंहितां यतम ऋषिन् नारायणो अव्ययः नारदाय पुरा प्राह कृष्णद्वैपायनाय सह सवे मह्य महाराज भगवान् बातरिणः इमां भागवतीं प्रेतः संहितं वेदसंहितं एतं भक्षेत्यसो सुधः प्रक्षिप्य नैमिषालये तीर्थसत्रेकुलश्रेष्ठ संपृष्ट श्रीहरिण शमः गोपिका जीवनस्मन् गोविन्द गोविन्द अथ पञ्चमाध्यायः शेषोवाच अत्राणवर्ण्यते अभीष्टम विश्वात्मा भगवान् हरिः यस्य प्रसादजो ब्रह्मरुद्रः क्रोधसमुद्भवः तं तु राजन् मरिष्यति वसुबुद्धिममं जहे न जातः प्रागबोध अत्यः देहवत्पन्न रंक्षसि देहवत्पन्न रंक्षसि न जातः प्रागबोध अत्य देहवत्पन्न रंक्षसि न भविष्यसि पुत्रपौत्रादिरूपवान् बीजं कुर्वत् देहादिर् व्यतिरिक्तः यदा नरः यदः विसरच्छेदं पञ्चत्वात्यात्मनः स्वयं यस्मात् पश्यति देहस्य ततः आत्मः ह्यजो अमरः कड़े भिन्नः यथा आकाशस्यात् यदा पुरा एष देहे मृते जीवो ब्रह्म सम्पद्यते पुनः मनः स्वजते वै देहान् गुणान् कर्माणि चात्मनः सन्मनः स्वजते माया ततो जीवस्य संसतिः स्नेहादिष्टानवत्याप्ति संयोगो यावदीयते ततो देवस्य देवत्वं एवं देहकृतो मद्भवः रजसत्त्वतमोऽप्यः राजायते अद विनश्यते न तत्रात्मा स्वयं ज्योतिर्यो व्यक्ताव्यक्तयोः परः आकाशैव चातरः ध्रुव अनन्तोपमस्ततः एवम् आत्मानमात्मस्थम् आत्मनैवामृष प्रभो बुद्ध्यानुमानं गर्भिण्यां वासुदेवान् चिन्तया प्रवाक्येन न त्वं दक्ष्यति तक्षः मृत्यवः न वदक्ष्यन्ति मृत्युन मृत्युमेश्वरम् अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षणात्मानम् आत्मन्यादाय निष्कले दशन्तं दक्षकं पादहेलिहाणं विषाणनैः न तक्षसि शरीरं च विश्वं च पृथक् आत्मनः एतत्यगदन्तादः यदा आत्मा पृष्ठपानतभः हरेर्विश्वात्मनश्चेष्टां किं वो यः शोधमिच्छसि श्रीहरे नमः शमः गोपिका गोविन्द आद षष्ठाध्यायः सुतवाच एतन्निशम्य मननाभिहितं परीक्षित्य व्यासात्मजेन जखिलात्मतृषा समेन तत्पादमूलमुपसृत्य अदिनमुत्ना भक्ताञ्जलि तमितमाह स विष्णुराधः
आदिवाचन सिद्धास्मि आणिकलिदास्मि भवदा करुणात्मनः साविदर्यश्च मे साक्षात् अनादिनितनो हरिः नाथ्यात्पदमहम वन्दे महदाम् अच्युतात्मनाम् अक्तशतावदत्तेषु बोधेषु यदनग्रह पुराण संविदां यताम आशोष्म भवतो वयम यस्यम खडोत्तम श्लोको भगवान् अनुवर्ण्यते भगवस्तक्षकादिभ्यो नृत्यभ्यो न बिपेम्यहम् प्रविष्ट ब्रह्म निर्वाणम् अभयम दर्शितं त्वया अनुजान हिमां ब्रह्मण वाचम यच्चाम यदोक्षजेः मुक्तकामाशिकं चेतः प्रवेश्य रसितं यशन् अज्ञानं च सन्निरस्तम्यः ज्ञानविज्ञाननिष्ठयः भवदर्शितं क्षेमं परं भगवतपदम् सुदवाच इत्युक्तस्तम् अनुज्ञाप्य भगवान् बातरायण हे जगामभिक्षभिः साकं नरदेवेन पूजितः परीक्षितभिः आदेश आत्मनात्मना समादाय परं दत्यौ अस्पन्दासुर यदा तरुः पत्यौ अस्पन्दासुर यदा तरुः प्राकुलम बर्हिशासिनो गंगाकुल उदङ्मुखः ब्रह्मबोध महायोगी निसंगश्चिन्न संशयः तक्षक प्रखितो विप्रः कृत्येन तुजसूनुना अन्तकामन्तकं गच्छन् तदर्शपदि कश्यपम् तं दर्पयित्वा द्रवणेन निर्वध्यः वशहारिणम् तुजरूप प्रतिच्छन्नः कामरूप आदर्शं नृपं ब्रह्मवतस्य राजस्य देहो अहिकारलाग्निना अभो भस्मसात् सद्यः पश्यतं सर्वदेहिनम हाहाकार महानासिद्भुविके दिक्षु सर्वतः विस्मिता क्षभवन् सर्वे देवासुर नरादयः देवतन्तुभयोन्ते नेतृकन्दर्वाप्सरसो जगुः पवृषु पुष्पवर्षाणि विबुधा साधुवदनः जनबजः पुष्पपितरमः क्षत्वा तक्षक भक्षितम् यदा जहाव संस्कृतः नागानं सत्ये सहत्यजैः सर्पसत्ये समिताक्ष्णं दह्यमाणं महोरगान्ने दुष्पेन्द्रं भयसंविघ्नस्तक्षकः शरणं गियुः अपस्यंस्तक्षकं तत्र राजा परीक्षितोत्तजान् उवाच तक्षकदास्मानः दह्यदोर् अगाधमः तं गोपायदि राजन्राजथ सकृः शरणमागतम् तेन संस्तम्भितः सर्पस्तन्मा तस्मान्नग्नौ तदेत्यसो पारीक्षित इति श्रुत्वा प्राहत्य उदारधिः सगेन्द्रस्तक्षको प्रप्रानाक्नमो किमिति पात्यते तच्छत्वा आजुहुर्विप्रा सहेन्द्रं तक्षकमुखे तक्षकासु पदस्तेः सहेन्द्रेण मरुत्वदा इति ब्रह्मोदिताक्षेभिः स्थानादिन्द्र प्रचारितः अभूव सम्प्रान्तपदिः स विमानः स तक्षकः तं पदन्तविमानः सह तक्षकम् अम्बरात् विलोक्याङ्गिरः प्राह राजानं तं प्रगस्पतिः नैषत्वयः मनुष्यन्त्र पदमर्हति सर्पराट् अनिणः पीतम् अमृतमयः अमृतम् अनिण पीतम् अमृतमदं वा अजरामरः जीवितमरणं जन्तुर्गतिः स्वेनैव कर्मणा राजस्तदा अन्यस्य तथा प्रदादा सुखदुःखयोः सर्पचौराग्नि वित्युत्प्य शत्रुव्यात्यादिभिर्नृप पंचत्वं रच्यते नन्दुर्मुक्तेः आरब्ध कर्म तस्मात् सत्रमिदं राजन् संस्थियेदाभिचारिकम् सर्व अनाकसो तक्तः जने दिष्टं हि भुज्यते सदवाच इत्युक्तस्य तदित्याह महेशपाणिकिन् वचः सर्वसत्रात् उपरतः पूजयामास वाक्पतिं सैषा विष्णुर्महामाया वात्यया लक्षणा यया मुख्यञ्चैव आत्मबोध बोधेषु गुणवृत्तिभिः न यत्र तम्बित्य भयः विराजितः माया आत्मवादे असर्पितात्मवादिभिः न यत्र विवादः विवदसत् तदाश्रयो मनस्य संकल्प विकल्प वृत्ति यत् न यत्र सज्जं सृजितोभयो परमशयस्य जीवस्त्रिभिः अन्वितस्तहम् आदितत् उत्सादितं वाद्यवादकं निषिध्य चोर्मिन् विरमेत् स्वयं मुनिः परं वैष्णव आमणते तत् यन्यदि नैदित्यदत् उत्सशुक्रवः विसृज्य दौरात्यम् अनन्यसौहृदा हृदबहुह्यापसितं समाहितिः तयदत्त अधिगच्छन्ति विष्णुयत्त परमं पदम् अहममेति दैदौर्जन्यं न तेषम देहकेहजम् आदिवादं स्तुतिक्षेदः नावमन्येन कञ्चन न च मम देहमाश्रित्य वैरं कुर्वीदरूपेण चित्ति नमो भगवते तस्मै कृष्णाय हुण्डमेधसे यत्पादं बुर्गत्याणात् संमिदमत्यकामिमां शृणुवाच व्यासशे वेदाचार्यैर्महात्मभिः वेदश्च वेदव्यस्ता यदत् संज्ञाविदेहिनः सुतवाच समाहितात्मनो ब्रह्मणः परमेश्वरः इत्याकाशात् अवुन्नादो यत्रोधात् विभाव्यते
यद् वासनया ब्रह्मणि योगिनः परमात्मनः द्रव्यक्रियाकारकाख्यम द्वित्वा यान्त्यमुर्अपुनर्भवः अतः अवतृतीयङ्गारौ यो अव्यक्त प्रभव स्मराटे यत्र लिंगम भगवतः ब्रह्मणः परमात्मनः शृणोति यमं स्फुटम शुद्धसत्व च सुनिदृक् येन वाक्य विद्यते यस्य व्यक्त आकाश आत्मनः सदामनः ब्रह्मणः साक्षात् वाचक परमात्मनः स सर्वमन्त्रोपनिषत् वेदबीजम् सनातनम तस्य आसुस्त्रयो वर्णः तस्य आसुस्त्रयो वर्ण आकारात्य भृगत्वः राजन्ते यस्त्रैः बहवः गुणनामार्थवृत्तयः अतः अक्षर समां नायम् असृजत् बहवणजः अन्तस्तोष्मस्वरस्पर्श रस्वदीर्घादिलक्षणं येन स चतुरः वेदस्य चतुर्भिर्पदनिर्विभो सव्यहृदिकान्य सोङ्गारश्चातुर्होत्र विवक्षया पुत्रान् अत्यापयात् तांस्तु ब्रह्मऋषिन् ब्रह्मगोवितान् यद् धर्मोपदेष्टारः पुरुषोपत्रप्य समादेशन देहे परम्परया प्राप्तस्य तत्तच्छिष्ये तदप्रतः चतुर्युगैस्वतः बलस्तः त्वापराधव महर्षिभिः क्षीणायुषः क्षीणसत्त्वान् दुर्मेधामीक्षतवार्धः देहान् ब्रह्मऋषिव्यस्यन् हृदिस्थाच्युतः चोदितः कस्मिन्नभ्यन्तरे ब्रह्मणे भगवान् लोकपावनः ब्रह्मेशाच्ये लोकपाले याचितो धर्मगुप्तये पराशरात् सत्यवत्याम् अंशांशकरया विभुः अवधिर्नः महाभाग वेदं चक्रे चतुर्वेदं ऋक्कादर्वयज साम्नां रासिन् अनुत्तुत्य वर्गशः सदसः संहिता चक्रे मन्दिरमणिकणा इवः दासंस चतुरः शिष्यानुबाहूय महामतिः एकैकम संहितं ब्रह्मन् एकैकस्मै अदो विभो वैलयः संहिताम् आत्यं बहुरचाख्यम् उवाचः वैशम्पायन संख्यायः निगताख्यम् यजुर्गणम् साम्ना जयमनिः प्राह ततः छन्दोग संहिताम् आद्रवाङ्गिरसं नामः स्वशिष्याय सुमन्त्रवे पैलः स्वसंहितां वोचः इन्द्र प्रमितये मुनिः भास्कराय च अप्यः शिष्येभ्यः संहितं स्वकाम् चतुर्थस्य बोध्यायः याज्ञवल्क्याय भार्गवः पराशराय अग्निमित्रे इन्द्र प्रमिति आत्मवान् आत्मानं अध्यापयत् संहितां स्वाम पाण्डुकेयं ऋषिं कविं तस्य शिष्य तदेवथ सौभर्यादिप्य वोचवान् सागल्यस्य सदः स्वां तु पञ्चदः व्यस्य संहितां वाच्यमुत्कलशालीय गोगल्य शिशिरेष्पदात् त्यागकन्यस्य तशिष्य सनिरुक्तां स्वसंहितां बलाकपेजवैताले विरजेभ्यो तदो मुनिः भास्करिः प्रतिशाखाभ्यो बालिगिल्याख्य संहितां चक्रे बालाय निर्पत्यः खासारश्चैव तां ततः बक्रुषः संहिता ह्येदः येभिर्ब्रह्मर्षिभिर्धृतः सत्त्वजच्छन्तसंप्या संसर्गोभिः प्रमुच्यते वैशम्पायन शिष्याभिः चरकात्पद्यभो अपवन्ने यच्चरब्रह्महत्यां हक्ष यच्चरब्रह्महत्याहं श्रवणं स्वगुरुर्वदम् याक्तमर्क्यश्च तस्य आहो भगवान् कियत् सरिदेनार्थसारणं सरिष्याहं सुदुश्चरम् गुरुराप्याह गुरुविदः याख्यलं त्वया विप्रापमन्त्र शिष्येन मददीतं तचास्विति देवराद सुदस अविच्छत्तित्वा यजुषां गणम् अदो गदाधः मणिः तदुषस्थान यजुर्गणान् यजुंशत्तित्तिरः बुद्धः तल्लोलपतियो आदुतः तैत्तिर्यायुधिः यजो शाखः शासन सुपेशलः याज्ञवल्क्य सदो ब्रह्मण सन्तांस्य अधिकवेशयन् पुनरविद्यमानः सुपदस्ते अर्कमेश्वरम् याज्ञवल्क्य उवाच ओं नमो भगवते आदित्याय अखिलजगदात्मा स्वरूपेणः कालस्वरूपेण चतुर्विधं मूढ निकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि चाकाश इव उपाधिना व्यवदीयमानो भवान् एक एव क्षणलव निमेष अवयवोपचितः संवत्सरगणो नापमादान् नवो संवत्सर फले नापमादान् विसर्गाभ्यामिमां लोक यात्रामनुभवति यदुभाव विबुधशत स वितरत
तपत्यनुसवनम् अनुसवनम् अहरह रामनाय विधिनोपदेष्टानं विविधो विविधो विधिनोपदिष्टमानानाम् अखिल दुरित रजन बेचापवर्जन भगवतः समापिधीमहि तपनमण्डलम् जय हवापः स्थरचल निखरानम् यज निखेतनानां मनयन्त्रिया असुगणान् अनात्मनः स्वयम् आत्मन अन्तर्यामि प्रचोदयति स्वयमात्मा अन्तर्यामि प्रचोदयति ये एवं लोकम् अधिकारालः वदनान्तकार संज्ञा जागर गृह गिलिदम ऋतकमिव विचेतनम् अवलोक्य अनुकम्पयः परमकारुणिक यक्षयैवोत्ताप्याह आहरः अनुसवनमशयसे स्वधर्माख्यात्म अवस्थाने प्रवर्तयत्यवनि पदिरिवा साधूनां वयम् उदिरयन्नडति परिद आशा पारिस्तत्र तत्र कमलं केशाञ्जलिभिर्उपहृतार्हणः अतः भगवान्स्तवः शरणनलिन युगलं त्रिभुवनगुरुभिर्वन्दितम् अहमयात् यामयजुः काम उपसरामिति सदवास एवं सदः सभगवान् आजुरोपतरो हरिः यजंस्य यादयामानि मुनयः अदत् प्रसादितः यजुर्वेद आहारोच्चाकः रसपञ्च सतिर्विभुः चक्रवाचभन्यस्तः खान्ममात्यन्दिनातयः जयमिनः सामकस्यासित् सुमन्तस्थनयो मुनिः सुन्वांस्तु तत्सुतास्ताभ्यां यैकैकां प्राहसंहितां सुगर्मः चापि सत्यचक्षिः सामवेदतरोर्महान् संहिताभेदं सक्रिय साम्नाम तदोत्तरः हिरण्यनाभ कौसल्य पौष्यञ्जश्च सुकर्मणः शिष्यौ चक्रधश्चान्यः आवन्त्यो ब्रह्मवित्तमः उदिच्य सामः शिष्यः आसन् पञ्चशतानि वहि आवन्त्ययोश्चापि आवन्त्यो यश्चापि तंश्च सत्यान् प्रचक्षते लौकक्षीर मार्गले लौकक्षीर मार्गले कुलसीदः कुक्षीरे बच्च बहुशंची शिष्य जगुः संविदास्ते सदम कथः गिरणनाभस्य चतुर्विंशति संविदः शिष्यः वचः स शिष्येभ्यः शेष आवद्य आत्मवान् श्री हरि नमः शंसमः गोपिका गोविंद गोविंद आद सप्तमोऽध्यायः सदवाचन अधर्ववेद संबंधस्थः शिष्यमत्यापयत् स्वकाम संवितं स्वाभिपत्यायः वेद सदर्शय चत्वाशक्तवान् सौक्लायनिर् ब्रह्मबलिर्मोदोष ब्रह्मबलिर्मोदोष विपलायनी वेददर्शस्य शिष्यस्य पत्यशिष्यानदो दृढशृणु मोदशृणुको ब्रह्मन् जालिश्चाप्यदर्भवित् वप्रः शिष्य आदाङ्गरसः सयन्तवायान् एव च अधिगेदं सहितत्वे सावन्यात्यस्तदा परिः नक्षत्रकल्पशान्तिश्च कश्यपाङ्गिरसातयः एते अधर्वणाचार्य शृणुः पौराणिकान् मुने अज्ञारुणे कश्यपश्च सावनिरक्तवर्णः वैशम्पायन हारितौ षट्पहि पौराणिका इमे अधिगन्ते शिष्यान् संविदाम मत्पितर्मुखात् एकैकाम अहं येदेशां शिष्यः सर्वः समत्यगाम काश्यपाहं च सावर्णिः रामशिष्य अकृतवर्णः आदिमहि व्यासशिष्याश्चतस्रो मूलसंविदः पुराणलक्षणं ब्रह्मण ब्रह्मर्षिभिर्निरूपितं स्वनस्वः बुद्धिभाषत्य वेदशास्त्रानुसारतः सर्वः अस्यात् निसर्गस्य वृत्तिरक्षान्तराणि च वंशानि च धर्मसंस्थः हेतुराभाषयः दशभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदः केचित् पञ्चविधं ब्रह्मण महदल्पव्यवस्थया अव्यकृतगुणक्षोभान् महदस्त्रीकृतो अहमः भूतमात्यन्त्रियात्राणं सम्भवः सर्वमुच्यते पुरुषान् गृहीतानाम् एतेषां वासनामयः यशत्कायम समाहारो बीजात्यबीजं चराचरम् यत्र पोदानमाचराणमाचराणि च कृतास्मिन् नृणां ततः कामाच्छोदनायापीव रक्षाच्युतावरोह अवतारोह विश्वस्यानो युगे युगे मत्यर्षि देवेषु
अन्यन्ते यैस्त्रयित्विषः मन्वन्तरमणुदेहः मणुपुत्रः सुरेश्वरः ऋषय हंसावतारश्च हरिः क्षत्रे इदमुच्यते अक्षं ब्रह्म पशुदानम वंशस्त्रैकालिको अन्वयः वंशान् चैत्रं तेषां वृत्तः वंशतराश्च ये नैमित्तिक प्राकृतिको नित्यः आत्यन्तिको लयः संस्थितिः कविभिः भक्ता चतुर्दास्य स्वभावतः एतज्जीवास्य सर्गादि अविद्या कर्मकारकः यमचाणुशयनम् राहुर्व्याकृतं मुदापरे यदिरेखान्वयः यस्य जागृत् स्वप्न सुषुप्तस्य मायामयस्य सत्ब्रह्मः जीववृत्तिस्वाभाश्रयः पदार्थेषु यदा त्रैव्यं सन्मात्रं प्रभनामसु बीजादि पंचतान्तासु अवस्थासु युधायुधम बीजादि पंचतान्तासु अवस्थासु युधायुधम निरमेति यदा चित्तं हित्वा वृत्तित्रयं स्वयं योगेन वह तदा आत्मनं विदेहाय निवर्तते एवं लक्ष्याणि पुराणानि परापितः मुनिः अष्टादश प्राहो श्लोकानि महान्ते च ब्राह्मं पात्मं वैष्णवं च शैवं लैङ्गं सगारुडम् आराधेयं भागवतम् आग्नेयं स्कन्दसंहितं भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं सभामणं वाराहं मात्स्यं कौरवं च ब्रह्माण्डाख्यम् इति स्त्रीशब्दे ब्रह्मनिधं समाख्यातं साह प्रणयनं मुने शिष्य प्रशिक्षाणं ब्रह्मदेज विवर्तनं श्री हरे नमः शर्मः गोपिका गोविंद गोविंद अदाष्टमाध्यायः षडुवाच सोदजैवचरं साधु वेदतो वदतं वरं तमस्य अपारे प्रमदमण्डलं त्वमपारदर्शनः आहोच्यतं चिरायुषं ऋषिं बृहन्ततनयं जनाः यः कल्पान्ते उद्वरितो येन कस्तमिदं जगत् सबः अस्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गवर्षभः नैवादनाभि बोधनम सम्प्लवः को अभिजायते एक यवर्नवेः ब्राह्म्येन तदस पुरुषं किलः बडपत्रपडे दोगम शयनं त्यगमत्पदम् येषः संशय भूयानसुधः कौतूहलं यदः न तं नश्चिन्ति महायोगिनो पुराणेष्वपि सम्मतः सुतवाच प्रश्नस्तया महर्षि अयं कुतः लोकप्रमापहः नारायण कदा यतः परिमलापः तत्त्वजादिसंस्कारः मार्कण्डेयः कुतुक्रमात् चन्दांशदीत्य धर्मिणः तपस्वाध्याय संविदः बृहत्पदधरः शान्तो जटिलो फल्गुणाम्बरः पिप्रत् कमण्डलं तण्डमुपवीतं समेकलं कृष्णार्जुनं साक्षात्सूत्रं प्रशंसः नियमत्तये अज्ञार्कगुरुविप्राप्तस्वर्चयन् सञ्जयोर्हरिं सायं प्रातस्य गुरवेः पक्षमाहूर्य वाक्यतः बुभुजः गुरुपाणज्ञातः सपन्न चेदुभूषितः एवं तपस्वाध्याय बलः वर्षाणाम् आयुधायुधम् आराधयन् ऋषिकेशं जिज्ञ मृत्युं सुतजयम् ब्रह्म भूर्भुवः दक्ष ब्रह्मपुत्राश्च ये परिहे तदेव पितृबोधानिः येनासन् नदी विस्मितः इत्थं बृहत्पदतरस्तु तपस्वाध्याय संयमेः अत्यावदक्षजम योगे स्वस्थक्लेशान्तरात्मना तस्यैवञ्चतश्चित्तम् महायोगेन योगिनः व्यदीयाय महान् कालः मन्वन्तरः षडात्मकः एतत् पुरन्दर ज्ञातः सप्तमे अस्मिन् किलान्तरे तपविशङ्कितः ब्रह्मणारेवे तात्विकातनं तद्राप्सरः कामं वसन्तं मलयानिलो मणिः प्रेषयामास रजस्तोकमदौ ततः देवैः वद तथा शुभं जग्मुर्हिमात्रेः सर्वार्श्वोत्तरे अश्वपत्रादि यतः चित्राख्या च चलाविभो पदाशं पदं पुण्यं पुण्यत्वमदाचितं पुण्यत्वजफलाकीर्णं पुण्यामलचलाशयम् मत्त प्रमरभङ्गितं मत्त कोकिलकोचितं मत्त बर्हिनडालोपं मत्तत्वजफलाकुलं वायुः प्रविष्टो आदाय हिमनिर्जर शीघ्रान् सुमनोभिः परिष्वक्तो अभावुत्तम्बयन् स्मरन् निशावक्तः प्रवालस्तपहालिभिः गोपत्रमाला लता जालस्य तत्रासीत् कुसुमाकरः अन्वीयमाणः गन्धर्वगीतवादित्र युतकैः अतृष्यदात् भाषावेषु स्वस्ति युधपदी स्मरः तत्वाक्तं समवासिनं तत्सु सप्तकिरः वेणुदक्षं दरादर्शं मृत्युमन्तं विवाणरम् अन्तस्तस्य परतः स्त्रियो अधोः मुखायक जगुः निजङ्गवेन पाणवैः वात्यमं सकृतमनोरमं सन्तति अस्त्रं स्वदर्शि रामः पञ्चमुखं ततः मधुर्मनः रजस्तोक यन्त्रकृत्या व्यगम्बयन् क्रीडित्यः पुञ्जिकस्थल्यां कान्तुगहे स्तनपौरवात् प्रसन्नोद्विग्नं मध्यायाः केसरसंसितस्वजः यतस्ततो मत्पृष्ठे चालन्त्या अणुकन्तुकं वायुर्जहार तत्पाशा सूक्ष्मं त्रिडितमेकलं विसर्ज तथा बाणं मत्वतं स्वजितं स्मरः सर्वं तथा भवन् मोहमणीशस्य यदोत्यमः द इत्थम् अवकुर्वन्तो
मणिस्तत्तेजसा मणिः दह्यमानः निपिकृतो प्रभृत्या हि विवार्पकः इति इन्द्राणुचरेत् ब्रह्मण दर्शितः अपि महामणिः यन्नागताहमहो भावं न चित्रमा महत्सिः तस्मान्निस्तेजसं कामं सकलं भगवान् स्वराट् सत्त्वानुभावं ब्रह्मर्षिः स्वयं सभवत् परम तस्यैवं पुंसतश्चित्तम् तपस्वाध्याय संयमहि अनुग्रहाय अभिलाषिन् नरनारायणो हरिः दहो शुक्लकृष्णव नवकञ्चलोचनव सदुर्बुधो सौरव मल्गलाम्बरव सौरव मङ्गलगलाम्बरव पवित्रपाणिरवूपेतकम श्रीवृत्तकमण्डलं तण्डं व्रजं च वैष्णवं पराक्षमालामुद चन्द्रमार्जनं चेदं च साक्षात् तप एव रूपिणव तब तड़ित्वर्ण विसंगरोचिषा प्रासन ततो नो विबुधर्षपाच्छिदो देवहि बहुदुर्लभे नारायण ऋषिः दुष्टोत्ताया दरेण चैर्न नामाङ्गने तण्डवत् स तत्सन्दर्शनानन्द निवृत्तात्मेन्द्रियाशयः पृष्ठो रामासु पूर्णक्षो न सेहे दावुदीक्षितम् उत्थाय प्राञ्जलि ब्रह्म औत्सख्यात् आश्विषन्निव नमो नमः ईदीशानः प्रभाषे तत्कदाक्षरः दयोर् आसनम् आदायः पादयोर् अवनिच्य च अर्हिणानुलेपेन धूपमाल्यैर् अभूजयत् सुखमासनम् आसीनः प्रसादाभिमुखौ मुनिः प्रणराणं पादाब्जं गरिष्ठाविदम् अब्रवीत् मार्कण्डेयवाच किं वर्णये तपविभो यदुदितो असुः सस्पन्दते तमनुवाङ्मन इन्द्रियाणि स्पन्दन्ति बहि तनुकृतम् आज सर्वयोश्च स्वस्याप्यदाभि वजतामसि बाबुवन्तुः मूर्तिमहि भगवतो भगवस्य त्रिलोक्यः क्षेमाय नाभिवरमाय च मृत्युचित्यै नानाविवर्ण्य अविदु अन्यधनुर्न यदेतम षष्वापुणगससि सर्वमिवोर्न नाभिः तस्याविदुः स्थिरचरे सुदुर् अङ्घ्रिमूलम यस्तं न कुरु कर्म गुणखाडुच स्पृशन्ति यत्वैस्तवन्ति निनमन्ति यशन्त्यावीक्ष्णं ध्यायन्ति वेद हृदया मुनयस्तदाप्त्यै नान्यन्तवाङ्ग्य उपनयात् अपवर्गमूर्तेः क्षेमञ्जनस्य परितोभिः विद्मः ब्रह्म विवेत्य अलमदो त्रिपरात्तदृष्ण्यः पारस्य दे किमुदः तत्पद बोधिकाणम तत्त्वहि भजामि वदति यस्तद्व तद्वै भजां रुदति यस्तव पादमूलमहित्वेदम् आत्मच्छदि चात्मगुरो परस्य देहत्यापत्रम् देहात्यपार्थम् असदन्त्यम् अभिज्ञमात्रम् देहात्यपार्थम् असदन्त्यम् अभिज्ञमात्रम् विन्तेते तर्हि मनीषितात्म सत्त्वरजस्तमिति तवात्मकन्तो मायामयः स्थितिलयोदये हेदवो अस्य यदा तदा यद्यपि सत्त्वमयी प्रशान्त्यै नान्यनृणम रसनमोहवीर्यश्च यां तस्मत्तवेह भगवन्नतः तावकानां शुक्लां धर्म स्वदयिताम असला भजन्ति यत्सान्त्वतः पुरुषरूपं वसन्ति सत्त्वं लोहो यदहो अभयम् उदात्मसुखं न चान्यत् तस्मै नमः भगवते पुरुषाय भुम्ने यस्वाय विश्वगुरवे फलदेवतायै नारायणाय ऋषिये च नरोत्तमाय हंसाय संयतगिरहे निगमेश्वराय यं वैनवेदः वेदाक्षपदेर्ब्रवत्तिः सन्तम स्वगेष्टसुषु कृत्यभिः तत्पदेषु तन्माया आवृतमतिः स वो ये साक्षात् आच्यस्तवा किल गुरोः उपसत्य वेदम यत्तर्शनं निकमः आत्मनः प्रकाशमुमुच्यन्ति यत्कविः अजपरा वेदन्तः तं सर्ववादविषय यदिरूपशैलमन्ते महापुरुषम् आत्मनिगूढबोधमे श्री हरे नमः शं स्मरण गोविंद गोविंद अदनवमोऽध्यायः सुदवाच संस्कृत भगवानित्तम मार्गण्डेयेन धीमता नारायणो सभापेदः अहं श्रीभुवना च बहु ब्रह्मर्षि वज्यासि सिद्ध आत्मसमाधिनः मह्ये भक्त्या अणवायञ्ज तपस्वाध्याय संयमे हि
वयं तु वरदस्तास्म तद्ब्रह्म तद्ब्रह्मवृदचर्यया वरं प्रदिच्य वर्तन्ते वरदेशात् अभीप्सितं रश्मिवाचनं ते देवदेवेश प्रपन्नाति हराच्युतः वरेणैदावदालं न यत् भवान् समदर्शयः गृहीत्वा आजादयो यस्य श्रीमत्पादाब्ज दर्शनं मनसयोः भक्वनः स भवान् मे अक्षकोधरा आदाप्यम्बुज पात्रक्षः पुण्यश्लोकः शिखामणे रक्ष मायां यदा लोकः सबालो वेदसद्विताम् सदवाच ईडतः अच्युतः कामदर्शिनः भगवान् मुनेः तद्स्मरेण भागवते पदर्यासमेश्वरः तमेह चिन्तयन् आप्तं ऋषिः स्वासमयेव सः असन्याज्ञात्क सोमा भू वायु वेदात्मसु ध्यायन् सर्वत्र च हरिम भावत् तैर्भुजयते क्वचित् भुजं विसस्मरः प्रेम प्रसर सम्प्रदः तस्यैकदः पुष्पश्रेष्ठ पुष्पपत्रादले मुनेः उपासनस्य सन्ध्यायां ब्रह्मन् वायुरवुन् महान् तं छन्द सप्तं समुदीरयन्तं बलाहग अन्वपवन करलः अधस्तविष्टा मुमुक्षस्थलिद्भिः स्फुरन्त उच्चैः अविवर्षधाराः अधो व्यदुष्यन्त सदसमुत्रः समन्तत स्मातलमाकृसन्तः समीरवेगुर्मिर्वकुरसनक्रन् महाभयावर्त गभीर वोषः अन्तर्बहिश्चाद्भिर् आदित्यभिः करैः पदाभिदं जगत् सदुर्वेदं यक्षसहात्मनः मनिः चलाप्रदं क्ष्मां विपणः समत्रसत् अस्य विमुत्विक्षत पूर्वविवेशनं प्रपञ्च नागुर्निद वार्मवाहार्णवः आवर्त्यमानो वर्षद्भिरम्बुदैः समाप्यतात् तीव्रवर्षात्रिभिः समं सष्मान्तरिक्षं सदिवं सभागणं त्रैलोक्यमाश्रित्य सह त्रिभिर् आपृतं स एवर्वरिदः महामणिर्ब्रह्म विक्षिप्य जडान्तवत् शत्रुर्परिदो मकरस्त्रिमिङ्गलैः उपत्रुदः वेचनवस्पदा हतः तमस्य पारे परिदः ब्रह्मणविदुः नैवेदकं कां च परिश्रमेषुतः क्वचिद्गतः महावर्षे परलस्ताडितः क्वचित् यादविर्पक्षतः क्वाभिः स्वयम् अन्योन्यं गादिभिः क्वचित् चोकं क्वचिन् मोहं क्वचित् दुःखं सुखं भयं क्वचिन् मृत्युम् अवाप्नोति व्यात्यायादिभिरुदार्तितः आयुधायुधवर्षाणां सहस्राणि सदा नित्यः यदि ब्रह्मदस्तस्मिन् कृष्णमायावृतात्मनः न कदाचित् ब्रह्मस्तस्मिन् पृथिव्याः कगुदितजः न्यक्रोधबोधं ददृशे फलपल्लवसोपितं प्रागुत्तरस्यां साकयं तस्यापि तदृशे शिशुं दयानं पद्मपुटके प्रसन्तं प्रपयातमः महामरकतस्यां श्रीमत् वदनपङ्कजम् अम्बकरिवं महोरस्कं सनासम सुन्दरभ्रुवं श्वासचैत् अलहाबादं काम्बुश्रीकर्णदाडितं पितृमातरमाशेष चोणायुधं सुतास्मितं तत्पकर्णावपाङ्गं हृत्याहासावलोकनं श्वासजत् बलिसंविघ्नं निम्ननाभितलोदरं चार्वङ्गुलिभ्यां पाणिभ्यां उन्नीयं शरणं गेन्द्राय विप्रन्तोदयन्तं यक्षविस्मितः दर्शनात् तद्दर्शनात् वेदपरिश्रमोदः प्रत्फुल्लहृतपद्मविलोचनाम्बुजः प्रष्टुरामात्पुदं भावशङ्कितः प्रश्नपरस्तम तत्सार बालकं तावच्चिशोर्वै ससिदेन वर्गवः शान्तशरीरम् असगो यदा विशत् तत्रापिधो न्यस्तपश्च कृष्णसो यदा पुरां मुख्यतीव विस्मितः संरोदसी बहणान् अतिसागरान् देवान् सवर्षान् सौभः सुरासुरान् वनान् हितेशान् सरितः पुराकरणकेडान् व्रजान् आश्रम वर्तनमप्रत्ययः महान्ति बोधान् यत भौतिकान्यसौ कालं च नानायुध कल्पकल्पनम् कल्प कालं कल्पकल्पना महान्ति बोधान् यतः भौतिकान्यसौ कालं च नानायुग कल्पकल्पनम् यत्किञ्चित् अन्यत् व्यवहारकारणं तदर्श विश्वं सदिवावभासितं हिमालयं पुष्पवहं च दामनदीं निजाशं तत्र ऋषीन् अपश्यत् यशं विपश्यत्
श्वसितान् शिशोर्वैः बहिर्निरस्तं न्यवदल्लयाप्तो अस्मिन् प्रतिभः कौदिः प्ररूढमपडं च तत्पर्णपडे शयानमदोहं च तत्प्रेम सदा स्मितेन निरीक्षितो अपाङ्गनिरीक्षणेन आददमबालकं वीक्षय ध्यानोदयप्राप्यन्तष्टितं यद्धति आप्याद आदिसंपृष्टः परिष्वक्तम् अदोक्षजम् तावत् स भगवान् साक्षात् योगादेशो मुहुर्षयः अन्ततः ऋषेर्स्यत्यो यदेहानीश निर्मितान् पवनपद पवनपद बडो ब्रह्मण शरणमदोह संप्लवः तिरोदाहि क्षणातस्य श्वासमे पूर्ववत् स्थितः श्री हरिमशंसनः गोपिकागणः गोविन्द गोविन्द जय जगन्नाथ जय जय राम रमांचने संकी जय आज दशमध्यायः सदवचन दैवम् अनुभूयेदम नारायण विनिर्मितम वैभवम् यः माया यस्य तमेव शरणं देहो मायदेव च प्रपन्नास्म अङ्घ्रिमूलम आङ्ग्रिदेव प्रपन्नाभयदं हरिः यन्माय्या विभवतः मुख्यन्ते ताणकाशया सदवाच तमेव निपुतात्मानमपि विषयः दिव्यपर्यटन्ने तत्रान्ते भगवान् तत्र ततः स्वगणैर्भूतः अधोम तं ऋषिं दीक्षः निकिरीशं समुपासत पश्यमं भगवान् विप्रः विपुतात्मेन्द्रियाशयं निपुतोद दशप्रादम पादापाये यदा तपं कल्पस्य तपसा साक्षात् संसिद्धिं सिद्धितो भगवान् श्रीभगवान् नैवेच्यात्याशिष स्वाभिः ब्रह्मऋषिमोक्षमाप्युत भक्तिं परां भगवती रक्तवान् पुरुषाब्जये आदावे संवदिष्यामो भवान् एतेन साधुहायः परमो लाभो परिणाम साधु समागमः तद्वाचये स्थित्वा तब वेयाः भगवान् स सदां करिः ईशानः सर्वविद्यानाम् ईश्वरः सर्वदेहिनां दयोरागमनं साक्षात् येषयो जगदात्मनो न वेदः रतदेवृत्तिरात्मानं यशमेव च भगवान् तत्तभिज्ञाः गिरीशो योगमाया आविशत्तद् गुहाकाशम् गुहाकाशं वायुचित्रमिवेश्वरः आत्मजपे शिवं प्राप्तं तडित् पिङ्गल जडातरं जडातरं प्रेक्षन्तसभुजं पांसमुद्यन्तमिव भास्करं व्याप्रचर्माम्बरधरं षोडकत्वाङ्गचंसुमिव सर्वैः अक्षमाला धमरुज कपाल असिधनु सह विप्रणसकदापादविचक्ष्य तदि यस्मतः किमिदं कुत येवेति समेधि समाधि विरदो मुनिः नेत्र उन्मील्य तत्विषे सकलम सोमया आगतम् त्रैलोकैकगुरम प्रणाम सरसा मुनिः तस्मिन् सवज्यं जदतात् सगणाः सोमयः स्वगतासन वात्यार्घ्यं कान्तशक्तिदोपदीपकैः आह चात्मानुभावेनः पूर्णकामस्य देवो हरवाम किवीशानः येन निर्गतम जगत् नमः शिवाय शान्ताय सत्पाय प्रमृडाय च अजोजषे आप्यकोराय नमस्तुभ्यं तमोजषे सुदुवाच एवं सुधः स भगवान् आदिदेव सदां गतिः परितुष्ट प्रपन्नात्म प्रसंस्तम् आभाषित श्रीभगवानुवाच वरं प्रणिष्व न कामं वरदेश वयं त्रयः अमगं दर्शनं येषां मत्य यत् विन्दते अमृतं ब्राह्मणः सदव सन्तः नित्यङ्गः बोधवत्सलाः एकान्तभक्तः अस्मासु निर्वैरः समदर्शनः सर्वलोकपालस्तान् वदन्ति अच्यन्त्य उपासते अहं च भगवान् ब्रह्मः स्वयं च हरिरेश्वरः नदिः मय्य अच्युताज्ये च पिता मन्पपि चक्षते आत्मनश्च जडश्चापि तत्पुरुष्मान् वयमिमहि न हस्मयानि न ह्यम्यमानि तीर्थानि न देवश्चेतनोज्जिताः देवपुणन्त्युर्गालेन योऽयं दर्शनमात्रतः ब्राह्मणेभ्यो नमस्यामो ये अस्मद्रूपं त्रयीमयं आत्मसमाधानं समाधानदव स्वाध्याय संयमः श्रवणात् दर्शनात् भावे महापातकिनो अभिवह शुष्यरन्नन्त्यचाश्चापि किमु सम्भाषणादिभिः श्रुत्येरन्नन्त्यचाश्चापि किमु सम्भाषणादिभिः सुदवाच इति चन्द्रलामस्य धर्मगुह्योपब्रह्मितम वचो अमृतायनं ऋषिर्नातृप्यते कर्मयोऽप्यपन्न स चरममायः विष्णुर्ब्राह्मितः कर्षितो प्रशमः शिववाकामृतस्थ क्लेशपुञ्चस्तमप्रवृत् ऋषिर्वाच अहो ईश्वरलीलेयम दुर्भाव्यः शरीरनम यन्नमन्ति शितव्यानि स्तुवन्ति जगदीश्वरः धर्मं ग्राह्येदं प्रायः प्रवक्तारश्च देहिनम् आचरन्ति अनुमोदन्ते क्रियमाणम् स्तुवन्ति च एतावता भगवतः स्वमायामयवृत्तिभिः न दृश्येत अनुभावस्तैर्
मायदः कुहं यदः दृष्ट्वेदम मनसा विश्वम् आत्मना अनुप्रविश्य गुणैः कर्म गुणैः पूर्वभिरापादि कर्तव्यः स्वप्रदुःख यदः तस्मै नमो भगवते त्रिगुणाः गुणात्मनः केवलाय त्रियाय गुरवे ब्रह्ममूर्तये कर्मणेन परम ब्रह्मण्य परम तत् तद्दर्शनात् पूर्णकामः सत्यकामः पुमान् भवेत् परमेहं वृणे अतः पूर्णात् कामाभिवर्षणात् भगवत्याच्युतां भक्तिं तत्परस्य तथा तयि सदवाच इत्याच्युतः अभिष्टदश्च मनः सुक्तया ग्रहः तमः भगवान् सर्वः सर्वया चाभिरन्तितः कामो महर्षि सर्वायं भक्तिमांस्तं मादोक्षज आकल्पन्था तो बढ़ पुण्यम अजरा अमरता तथा ज्ञानत्रयकालिकम ब्रह्मण विज्ञानं च दीर्घविरक्तिमत् ब्रह्मवर्चस्विनः भूयात् पुराणाचार्यदास्तु दे सदवाच एवं वरान् स मुनिः तत्त्वाघात्रयक्ष ईश्वरः दैवीः तत्कर्म कथयन् अनुभूतं पुरामुना स्व आप्यावाप्तं महायोगः महिमा भार्गवोत्तमः दशरथ अधुनाप्यत्ता हरवेहान्ततां गतः अनुबद्धितं यदत्ते मार्कण्डेयस्य उद्यमतः अनुबोधं भगवतः माया वैभवम् अद्भुतम् एतत् केचित् अभित्वांसो माया संस्कृतिमात्मनः अनात्यावर्तितं प्रणम कदाचित् कर्म प्रत्यक्षते ये एवं वेदत् भृगुवर्यवर्णितम तदङ्कपाणिर् अनुभावभावितम संशापयत् संशुनुयादु तावभौ दयोर्न हर्माशय संसदिर्भवेत् श्रीहरि नमः संशयः गोपिकाचरणस्मरणं गोविन्द गोविन्द अदे कद सत्यः सौनवाचन अदेमम् अर्थं पृच्छामः भवन्तं बहुवित्तमम समस्त तन्त्राप्तान्ते भवान् भागवत तत्त्ववित् तान्त्रिकः परिचय राजां केवलस्य श्रियपरिः अङ्गोपाङ्गायुधा कल्पयन्ति यथा च यैः तन्नः वर्णैवर्तन्ते क्रियायोगम् अपुबुत्सदं येन क्रिया नैपुणेन बध्यो याया धमत्यतां सदवाच नमस्कृत्य कुरुन् भक्षे विभूतिर्वैष्णवी रवि या प्राप्त वेदतन्त्राभ्याम् आचार्यैः पद्मजादिभिः मायात्य न विस्तरतः स विकारमयो विराट निर्बधः दृश्यते यत्र सचित् के वमनत्रयम् एतत् परुषं रवं बहु पादौ त्यौ शिरो लभः नाभि भूसौच अक्षिणी नासे वायुकर्णव दिशप्रभुः प्रजापतिः प्रजननम् अपानः मृत्युरिषुधुः तद्बाहवो लोकपाल मनश्चन्द्रप्रभो यमः तज्जत्रः अधरः लभो तद्धः जस्नान् स्मयो ब्रह्मः गौमणिः भूरः पुम्नः मेघ पुरुषमुत्तजः यावान् यम वै पुरुषो यावत्यः संस्तुया विनः तावान् असो अभि महापुरुष लोकसंस्थयः कौस्तुभव्यपदेशेन स्वप्नज्योतिर्विवर्त्यजः तत्प्रभाव्यापिनी साक्षसी वत्समरसा विभुः स्वमायं वनमालाख्यं नानागुणमयीं ददत् आसचन्दमयं वेदमं ब्रह्मसूत्रं त्रिवृत्तस्वरं विभक्ति सांख्यं योगं च देवः मकरकुण्डले मौलिं पदं पारमेष्ठ्यं सर्वलोहाभयङ्करम् अव्याकृतम् अनन्ताख्यम् आसनं यदधिष्ठितः धर्मज्ञानादिभिर्युक्तं सत्त्वं बद्धं विभोज्यते ओजसः बलयुतम् मुख्यतत्त्वं कथं तत् अवं तत्त्वं तदपरम तेजस्तत्त्वं सुदर्शनम् अवोनिपं नभस्तत्त्वम् असीम सर्व तमोमयं कालतत्त्वं तदसङ्गम ततः कर्ममयो शुद्धिम् इन्द्रियाणि शरणाहुर् आहुतिरस्य स्यन्तनम् तन्मात्रान्यस्याभिर्व्यक्ति मुत्रयात् क्रियात्मतां मण्डलं देवयजन दीक्षा संस्कार आत्मनः परिचर्यः भगवता आत्मनः तददीक्षयः भगवान् मकशब्दात्तम लीलाकमलमुत्पहन् धर्मयशस्य भागंश्चामरव्यजने अवजत् भगवश्चामरव्यजने अवजत् आदवत्तन्त वैकुण्ठं त्रिजः कामाकुतोपयम् त्रिवृत्तदेवः सुवर्णाख्यो यज्ञं वहति पुरुषम् अणवायिनी भगवदेशीः साक्षात् आत्मनो हरिः तन्त्रमूर्तिर्विदितः पार्षदादिभ्यः नन्दादिभ्यः अष्टभस्ताश्च दे अणिमात्या हरिर्गुणः वासुदेव संकर्षणः प्रत्युम्न पुरुष स्वयं अनिरुद्धे ब्रह्मण मूर्तिव्योः अभिधीयते स विश्वैस्तैजस प्राक्षस्तरीय इति वृत्तिभिः अत्यन्द्रियासयज्ञानिर् भगवान् परिपप्यते अङ्गोपाङ्गायुधा अकल्पिर् भगवंस्तच्चतुष्टयम्
चतुष्टयम् तस्मात् सदुर्मूर्तिर्भगवान् हरितस्परः तजोरसवः स एव ब्रह्मयोनिः स्वयं तृप्ते स्वमहिम परिपूर्णः माया च स्वयै दत्ते स्वरिति हरदिपादित्याख्या अणाप्रताक्षो आदित्याख्याया अणाप्रताक्षो हरेर आत्मलप्यः श्रीकृष्ण सकलविष्णु ऋषभ आवनितृक् राजन्य वंशदहरणा अणवृक् वेद्य गोविन्द गोप वणिदा प्रजभृत्य गीतं तीर्थशव श्रवणमङ्गल पाहि वृत्त्यान् वेदं कल्यावुत्तायः महापुरुषरक्षणं तच्चतः प्रयतो च ज्ञात्वा ब्रह्मवेद गुहाशयम् शृणुवाच सुखो यतः भगवान् विष्णुराधाय सुन्दरः सौरो वनो मासि प्राणावसि तप्तकः तेषां नामानि कर्मणि संयुक्तानाम् अधीश्वरैः लोहिनः सत्यधारणमयोहं सूर्यात्मनो हरिः सुतवाच अनात्यावित्यया विष्णुरात्मनः सर्वदेहिनां निर्मितः लोकतन्त्रो यमलोकेषु परिवर्तते एक एव हि लोकानामसोच आत्मा आदिकर्तरिः सर्ववेदक्रियामूलं ऋषिभिर्बहुतोदितः कालदशक्रियाकारणं कार्यमागमः द्रव्यकपलमिधिः ब्रह्मन् नवदत्ताजया हरिः आत्मादर्शत्वादर्शसु भगवान् कालरूपदृक् लोकतन्त्राय सर्वैः पृथक्त्वादर्शभिर्गणैः पादः कृतस्थलैः खेदिर्वासुकी रथकन्मुने खेदिर्वासुकी रथकन्मुने पुलस्यस्तुम्बरुदिति मधुमासम नयन्त्यमे अद्य महाफलः अदौचा प्रहिर्हि पुञ्जिकस्थले नाथकच्छनेशश्च नयन्ते तस्मादपम मित्रातिः पौरुषेय अधः तक्षको मेनका हः अधः स्वनिधिः अधः शुक्रस्मासम नयन्त्यमे वसिष्ठवर्णः रम्भः सकजन्यस्तदा शुक्रचित्रस्वनश्चैव शुचिमासम नयन्त्यमे इन्द्रविश्वाससु यशोदा हेलापत्र सताङ्गिरः प्रम्लोच रक्षसो पाद्यः नवमासं नयन्त्यभिः विवस्वान् उग्रसेनश्च आसारणो भृगः अणुलोच सङ्गबालो नवस्याख्यम नयन्त्यमि कोशा धनञ्चयः पादः सुषणः सुचिस्तदा कृताचि गौतमश्चेदि तमो मासं नयन्त्यमे चतुर्वच्छ हरत्वाच पर्जन्य शरणचित्तता विश्व ऐरावतश्च अवश्यं नयन्त्यमे आसाम् अदंस हास्यवस्तादाक्ष्यम् तदसेनस्य तदर्पशि वित्तचतुर्महासङ्ग सहो मासं नयन्त्यमे पूज्यो अरिष्टनेमिर्वर्णः आयुश्च पञ्चमः कर्कोडः पूर्वसिद्धिः पुष्यमासं नयन्त्यमे त्वष्टः रुचिकदलयः कम्बलश्च तिलोत्तम ब्रह्म वेदो अधः सदजित् तत्रष्ट वशम्बरः विष्णु अस्पतरो रम्बासूर्यवच्चाश्च सत्यजित् विश्वामित्र महावेद पूज्यमासम नयन्त्यमे यदा भगवतः विष्णु आदित्यस्य बभूतिः स्वर्धम सन्त्ययोर्नृणाम हरन्त्यं दिने दिने तादृशस्वपि सम्भाषेषु देव असुभ षड्भिरस्य वैं चलन् समन्तात् दर्दे परत्रयः च सन्मदिम सामृक्यजिभिस्तल्लिङ्गे ऋषयः संस्तवन्त्यमुम् कादर्वास्तवं प्रहायन्ति रन्त्यन्ते अप्सरसो अकृतः उन्नह्यन्ति रदङ्गानः ग्रामन्त्यः रदयोचकः चौर्यन्ति रथं पृष्ठे नैदतः बाणशालिनः बालिकल्यः सहस्राणि षष्टिब्रह्मर्षयो अमलः परतः अभिमुखं यान्ति स्तुवन्ति स्तुतिभिर्विपुम एवं क्षणादिनिधनं भगवान् हरिकेशवः कल्पे स्वमात्मानं वीक्ष्य लोहान् अवत्य च श्रीनमः गोपिका जवनस्मन् गोविन्द अदत्वादशाध्यायः सोदवाच இந்த அத்தியாயம் படிச்சா பாகவதம் பூரா படிச்ச அது எப்படி பாகவதம் பூரா படிச்ச பலன் கிடைக்கும் தெரியல, ஆனா மகான்கள் சொல்றாங்க இந்த அத்தியாயம் படிச்சா பாகவதம் பூரா படிச்ச பலன் கிடைக்கும்னு சொல்றாங்க. படிச்ச பலன் கிடைக்கும், பச்ச ஒரு திருப்தி கிடைக்கும், அந்த அளவுக்கு மொத்தம் கவர் ஆயிருக்கும் இந்த அத்தியாயத்துல பார்த்தா. அதான் சொல்றாங்க போல இருக்கு மகான்கள் தான். சரி படிக்கலாம். அதை துவாதச அத்தியாயா இந்த அத்தியாயம் படிச்சா 12 ஸ்கந்தம் 12 அத்தியாயம் படிச்சா 12 ஸ்கந்தம் படிச்ச பலன் கிடைக்குன்னு மகான்கள் சொல்லியிருக்காங்க. நம்ம படிப்போம். அதை துவாதச அத்தியாயா சதவாச்ச नमो धर्माय महदे नमो कृष्णाय वेदसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् पक्षे सनातनान् कथितं प्राप्तः विष्णुचरितम् अद्भुतं भवद्भिर्यतहं पृष्टो नारायण पुरुषोचितम्
अत्र संगीतः साक्षात् सर्वपाप हरो हरिः नारायण ऋषिकेश भगवान् सत्पदं पदिः अत्र ब्रह्म परम गुह्यं जगतः प्रभवाप्ययं ज्ञानं च तत्त्ववाक्यानं भक्तं विज्ञानं संयुतं भक्तियोः समाख्यात वैराग्यं च तदाश्रयं परीक्षितं उपाख्यानं नारदाख्यानं एव च आयोपवेशो जाजर्षिर्विप्रसावात् परीक्षितः सुगस्य ब्रह्मर्षभस्य संवादस्य परीक्षितः योगधारणयुक्तग्रान्ति संवादो नारदाचियोः अवताराणि गीतं च सर्गः प्राधानिको अकृतः पितरोत्तम संपदः शत्रुमैत्रेयस्ततः कर्णसंविदा कृष्ण महावर्ष संस्थितिः तथा प्राकृतिकः सर्गः शब्दः वैकुतिकाश्चये तद् ब्रह्माण्ड संबोधि वैराज पुरुषयतः कालस्य स्थूलसूक्ष्मस्य पदि पद्मसमुद्भवः भुव पुत्रणे अम्बोधे हिरण्यक्षवधो यदा उत्पत्ति जघवा सर्गो उत्पत्ति वाक् सर्गो उत्पत्ति जघवाक् सर्गो तत्र सर्गस्तदैव च अत्र नारीनरस्याद यतः स्वयं भुवो मनः सदरुपचया स्त्रीणाम् आद्या प्रकृतिरुत्तमः सन्तानः धर्मपत्नीनां कर्तमस्य प्रजापतिः अवतारः भगवतः कपिलस्य महात्मनः देवहूत्याश्च संवादः कपिलेन च धीमतः नवब्रह्म समुत्पत्तिर् दक्षयज्ञ विनाशनम ध्रुवस्य चरितं पश्य पश्चात् उदो प्राचीन बहिषः नारदस्य च संवादस्ततः प्रयव्रतं त्यजः नव आवेस्ततः अणुः चरितं ऋषभस्य वर्धस्य च तीव्रवर्ष समुत्राणं गिरिनत्योपवर्णनम् वेदचक्रस्थं संस्थानं पादालनरकस्थितिः दक्षजन्म प्रचेदभ्यस्तत्पुत्रीणां च सन्ततिः यदहो देवासुर हरस्तिर्जङ् नखगगातिः त्वक्षस्य जन्मः नित्यमपुत्रयश्च त्रिजः दैत्यस्वरस्य त्वाष्ट्रस्य जन्मनिधनं पुत्रयश्च त्रिजः दैत्यस्वरस्य चरितं प्रह्लादस्य महात्मनः मन्मन्त्राणकथनं गजेन्द्रस्य विमोक्षणं मन्मन्त्रावतारश्च विष्णुर्हयशिरादयः पौर्वं धान्वन्त्रं वाच्य वामनं च जगत्पतिः क्षीरोदमदनं तत्त्वत् अमृतात्ते योगसाम देवासुर महायुतम राजवंशाणि कीर्तनम् इक्ष्वाकुजन्म तत्वंश प्रत्युम्नस्य महात्मनः लोकवाक्यानम् अत्रोक्तं तालवाक्यानम् एव च सूर्यवंशाणि कथनं शशादात्याः दिगादिः सौगन्यं छादसज्जतः खगुस्तस्य च धीमतः कत्पाङ्गस्य च मान्दतः सौगन्यं छादसज्जतः खगुस्तस्य च धीमतः कत्पाङ्गस्य च मान्दतः सौभरे सकलस्य च रामस्य कौसलेन्द्रस्य चरितं किल्पशापहं निमिर अङ्गपरित्यागो जनगणं च सम्भवः रामस्य भार्गवेन्द्रस्य निःशत्रुगणं प्रभः ऐलस्य सोमवंशस्य ययातिर्नहुषस्य च दौशेन्द्रभरतस्यापि सन्तनस्तत्सुतस्य च ययातिर्ज्येष्ठपुत्रस्य यदुर्वंशाणो अनिकीर्तितः यत्रावतीर्न भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततः वृत्तिश्च गोकुले तस्य कर्माणि अपाराणि कीर्तितानि असुरतृषः बोधनासु भयोपाणं सकलोच्चाटनं शिशुः प्रणावत्तस्य निष्पेषस्तथैव भगवत्सयो गणकस्य सहप्रादुः प्रलम्बस्य च संशयः गोवर्णं च परित्राणं दावक्ष्णे परिसर्पतः दमनं काळियस्याहेर्महाहेर्नन्दगोमोक्षणं तदसजतु कन्यानां यत्र दुष्टाच्युतो कृतिः प्रमादो प्रसादो रक्तपत्युक्यो प्रणम चाणतापनं गोवतनुत्तारणं च शक्रस्य सुरभेरद रक्ताभिषेक कृष्णस्य श्रीभिः च रात्रिषु शङ्खचूडस्य दुर्गुते पदो अरिष्टस्य दिकेशनः अपुरागमनं पश्चात् प्रस्थानं रामकृष्णयोः रजस्त्रीणां विलापश्च मधुरालोकनं ततः गजमुष्टिकचाणुरः कंसादीनं च योपतः मृतश्याणायनं सोनः प्रणः शान्तिपनेर्कुरोः मधुरायं निवसतः यत् चक्रस्य यत्तुयम् कृतमुत्तव रामाप्यं यतेन हरिणत्वजः जरासन्ध समानीद सैन्यस्य वक्षोपतः कादनं यवनेन्द्रस्य कुजस्थल्य निवेशनम् आदानं पारिजातस्य सुधर्मायः सुरालयात् विक्पन्यहरणं यत्ते प्रमद्यत्वशतो हरिः हरस्य नृपणं यत्ते बाणस्य भुजकृन्तलं राज्यदिशपदिं हत्वा कन्याणां हरणं च यत् चैत्यपौण्ड्रकशाल्वाणां तन्दवक्त्रस्य दुर्मदेः सम्पदः त्रिविधक्रीडः मरः पञ्चजनादयः महात्म्यं च पदस्तेषां वाराणस्याश्च दाहनं परावतरणं निमित्तीकृत्य पाण्डवान् विप्रसापदेशेन संहारः स्वकुलस्य च वत्तवस्य च सम्पादः वासुदेवस्य चात्पुतः
यत्र तत्र विद्या शकिला भक्तः तद्विपरीतयः तदुपपत्तिपरित्यागः आत्मयोगानुभावतः योगलक्षणवृत्तिश्च कलहो दृढम् उपप्लवः चतुर्विधश्च फलप्रलयः उत्पत्तिस्त्रिविधा तदा देहत्यागश्च राजसे विष्णुराधस्य धीमतः शाह प्रणयनं ऋषे मार्कण्डेयस्य सत्कृतः महापुरुषविन्यासः सूर्यस्य जगदात्मः इति चोक्तम् यजश्रेष्ठ यत्पृष्टाहमिहास्मि वः लीलावतारकर्मणिः कीर्तिदानीः सर्वसः परितः स्खलितश्चात् श्रुत्वा वा विपशद्ब्रुवन् हरये नमः हरये नमः हरये नमः इत्युच्यते सर्वपादकात् परितः स्खलितश्चात्तः श्रुत्वा वा विपशद्ब्रुवन् हरये नमः हरये नमः हरये नमः इत्युच्यते सर्वपादकात् संकीर्त्यमानो भगवान् अनन्त हरये नमः इत्युच्यते सर्वपादकात् परितः स्खलितश्चात्तः श्रुत्वा वा विपशद्ब्रुवन् हरये नमः हरये नमः इत्युच्यते सर्वपादकात् संकीर्त्यमानो भगवान् अनन्त सुधानुभव व्यसनं हि पुंसां भविष्यचित्तं विदुनोत्यशेषं यदा तमो अर्कम् अप्रमेवादिवादः निरस्तः यसधीरसत्करः न कथ्यते यत् भगवान् अदोक्षजः तदेव सत्यं तथैव मङ्गलं तदेव पुण्यं भगवत् गुणोदयं तदेव रम्यं रुचिरं नवं तदेव सस्वन् मनसो महोत्सवं तदेव सौहार्दवशोषणं दृढं यदत्तमश्लोक यशो अणिकीयते तदेव सौहार्दवशोषणं दृढं यदत्तमश्लोक यशो अणिकीयते न तत् वशश्चत्रपदं हरेर्यश जगत्पवित्रं प्रकीर्णित कथ्यचित् तत्त्वांशतीर्थं न तद् हंससेवितं यत्राच्युतस्तत्र हि साधुवामनः सवाक्यविसर्गो जनता का संप्लवो यस्मिन् तद् श्लोकम् अपत्तवत्यपि नामानि आनन्दस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यम् अप्याच्युतभाववर्जितं न शोभति ज्ञानमलं निरञ्जनं कुतः पुनः नश्यत्पितं कर्म यदप्यनुत्तमं यशस्वियं एव परिश्रमपरहो वर्णाश्रमाचार तपस्सुधार्दिषु अविस्मृतिः श्रीधरपादपङ्क्तयोर्गुणानुवाद श्रवणादिभिर्हरेः अविस्मृतिः कृष्णपदारविन्दयोः शृणोत्यपत्राणि समन्तनोति च सत्त्वस्य सत्यं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं प्रियं चक्रिया पदपरिभागः यश्चस्वत् आत्मन्य अखिलात्मबोधं नारायणं देवम् अदेवं विश्वम् अजस्रभाव अविवेश्य अहं च संस्मरित आत्मतत्त्वं सतं परमे परमर्षि वक्त्रात् तायविवेशेनुबधे वीक्षितः सदस्य ऋषिणाम महतं च शृण्वदाम एतद्वः विप्रः पत्न्योर्कर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभ विनाशनम एवं शावीय नित्यम यामक्षणम् आनन्दितिः सत्तवन्यो अनुशृणुयात् पुनत्यात्मनमेव सः त्वादस्यां एकादश्यां वा शृण्वन् आयुष्यवान् भवेत् आयुष्यवान् भवेत् पडत्यनश्नन् वैदस्ततः भवत्यपादगी पुष्करे मतरायं च द्वारवत्यं यदात्मवान् उपश्य संहितां वेदं पठित्वा मुच्यते भयात् द्वादश्यां एकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पडत्यनश्नन् द्वादश्यां एकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पडत्यनश्नन् वैदस्ततो भवद्दि अपादिकी पडत्यनश्नन् वैदस्ततो भवदि अपादिकी पुष्करे मतरायं च द्वारवत्यं यदात्मवान् उपश्य संहितां वेदं पठित्वा मुच्यते भयात् द्वादश्यां एकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पडति अनश्नन् वैदस्ततो भवदि अपादिकी पुष्करे मतरायं च द्वारवत्यं यदात्मवान् उपश्य संहितां वेदं पठित्वा मुच्यते भयात् देवतामणिः सिद्धपितरः मणवोद्भवा यच्छन्ति कामन् गुणदः शृण्वतो यस्य कीर्तनात् यजं सामणे ध्वज आदित्य अणुविद्यते मधुकुल्या कथकुल्या पयकुल्याश्च तत्फलं पुराणसंहितां वेदाम् आदित्य प्रयतो भगवता यतः पदं परमं भजेत् यत्र आदित्य आप्नुयात् प्राक्त्यं राजन्योत् अधिमेखलां वैश्यनिधिपतित्वं च स्वत्र सुत्यते पादकात् कालिमल संहति कालनो
अखिलेशो हरि इतरत्र न गीयते क्यपीक्ष्णम इह तु पुनर्भगवान् अशेषमूर्तिः हरिबडितो अणुपदं कदा प्रसङ्गहि तमहम् अजम् अनन्तम् आत्मतत्त्वं जगदुदयस्थितिः संयम आत्मशक्ति में तिब्बतिबिर अज सकल शंकरयाच्ये शंकराच्ये तर विशद नपम अच्छतम पदस्मे उपचित नवशक्तिभिः स्व आत्मन्य उपरचितं स्थिति स्थिर जंगमालयं याय उपचित नवशक्तिभिः स्व आत्मन्युपर उपरचित स्थिर जंगमालयाय भगवत उपलब्धि मात्र महाताम्ने भगवत उपलब्धि मात्रताम्ने सरल सभाय नमः सनातनाय स्वसुगन प्रद चेतस्तयुतस्तान्य भावो आप्याजित रचित लीला कृष्ण सारस्तदीयं यदनुदः कपिः यस्तत्त्वदीपं पुराणं तम् अखिल विजिनक्तं व्याससुनं नतोऽस्मि यदनुदः कपिः यस्तत्त्वदीपं पुराणं तम् अखिल विजिनक्तं व्याससुनं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धात् निरूपणं नाम द्वादशोऽध्यायः। श्री नमः। गोपिकार्जुनस्मरणं गोविन्द गोविन्द। अथ त्रयोदशोऽध्यायः। सुदवाच यं ब्रह्मवर्णेन्द्र रुद्रमरुधः स्तवन्ते दैवैः दिव्यैः स्तवैर्वेदैः साङ्गपदक्रमोपनिषदे गायन्ते यं सामगः ध्यानावस्थितः तत्कथेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सर्वसुरगणः देवाय तस्मै नमः। पृष्ठे प्राम्यदमन्तमन्तरं गिरि रावक्र खण्डूयनान्यत्रालो कमलाकृते भगवतः श्वासानिलः पान्तुपः संस्कारगण अणुवर्तन वसात् वेलानिफेनाम्बसां यादाम् अदन्त्रितम् जलनिधिर्नात्याभिः विश्रमं यदि वर्णसंख्या संभवति अस्य वाच्य प्रयोजने दानं दानस्य माहात्म्यं पाडादेश्च निबोधते राम सहस्राणि पात्रं पञ्चोनषष्टि च श्रीवैष्णवं त्रयोविंशति शैवगम तथाष्टौ श्रीभागवतं नारदं पञ्चविंशतिः मार्कण्डो नववाहनं च दशपञ्च चतुर्दश भविष्यं स्यात् तदा पञ्चशतानि च अष्टौ ब्रह्मवैवर्तं लिङ्गमे एकादशैव तु चतुर्विंशति वाराहं एकादशी सहस्रगम स्कान्दं शतं तथा शैखम पावनं दश कीर्तितम पूर्वं सप्तदशाख्यातं मात्स्यं तत्तु चतुर्दश एकविंशत् सौवर्णं ब्रह्माण्डं द्वादशैव तु एवं पुराणसन्दोहश्चतुर्लक्ष उदाहृतः तत्राष्टशतदशसहस्रं तत्राष्टदशसहस्रं श्रीभागवतमिष्यते। इदं भागवतपूर्वं ब्रह्मणेन अभिपङ्कजे स्थिताय बहुपीडाय कारुण्यात् सम्प्रकाशितम् आदिमत्यावसानेषु वैराग्यानं संयुतं हरिलीला कथाव्राताम् अमृतान् हरिलीला कथाव्रातामृतानन्दित सत्सुरं सर्ववेदान्तसारं चेत् ब्रह्मात्मैकत्व लक्षणं ब्रह्मात्मैकत्व लक्षणं हरिलीला कथाव्रात अमृतानन्दित सत्सुरं सर्ववेदान्तसारं यत् ब्रह्मात्मैकत्व लक्षणं वस्तु अद्वितीयं तन्निष्ठं कैवल्यक प्रयोजनं वस्तु अद्वितीयं तन्निष्ठं कैवल्यैक प्रयोजनं वस्तु अद्वितीयं तन्निष्ठं कैवल्यैक प्रयोजनं प्रोष्ठपत्यं पौर्णमास्यं हेमसिंह समन्वितम् अतः धियो भागवतं स यादिह परमं गतिं राजन्ते तावदन्यानि पुराणानि सदङ्गरे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परमं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते। तत्र सामृततीर्थस्य नान्यत्र स्यात् क्वचित् तत्र सामृततीर्थस्य नान्यत्र स्यात् क्वचित् यमुनाहं यदा गंगा देवानामच्युतो तद् यदा वैष्णवानां यथा शम्भुः पुराणानाम् इदं तथा वैष्णवानां यदा शम्भुः पुराणानाम् इदं तथा क्षेत्राणां जैव सर्वेषां यदा काशी ख्यानोत्तमः वैष्णवानां यदा शम्भुः पुराणानाम् इदं तथा क्षेत्राणां चैव सर्वेषां यदा काशी ख्यानोत्तमः
तदा पुराण प्राधानम श्रीमद्भागवतं ततः श्रीमद्भागवतं पुराणम् अमलं यत् वैष्णवानां प्रियं यत् वैष्णवानां प्रियं तस्मिन् पारमांस्यम् एकम् अमलं ज्ञानं परं गीयते तत्र ज्ञानविराग भक्तिसहितं नैष्कर्म्यम् आविष्कृतं यत् शृण्वन् विपणन् विचारणपरो भक्त्या विमुच्यन्नरः कस्मै केन विपासितो अयम् अदलो ज्ञानप्रतिभपरः तत्त्वभिनश्च नारदाय मुनिः कृष्णाय तत्त्वभिनः योगित्राय तथात्मनाथ भगवत्रादाय कारुण्यस्तच्युतं विमलं विश्वकमृतं सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे ये इदं कृपया कस्मै व्यासचक्षे मुमुक्षवे नमस्तस्मै भगवते वासुदेवाय साक्षिणे ये इदं कृपया कस्मै व्यासचक्षे मुमुक्षवे नमस्तस्मै भगवते वासुदेवाय साक्षिणे इदं कृपया कस्मै व्यासचक्षे मुमुक्षवे योगेन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्वदष्टं जो कृष्णराधम अमुमुचत् भवे भवे यदा भक्तिः पादयोस्तव जायते तदा कुरुष्व देवेश नादस्तं नो यद प्रभो नाम संकीर्तनं यस्य सर्वपाप प्रणाशनं प्रणाम दुःख समनः तं नमामि हरिं परम योगेन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्वदष्टं जो विष्णुराधम अमुमुचत् भवे भवे यदा भक्तिः पादयोस्तव जायते तदा कुरुष्व देवेश नादस्तं नो यद प्रभो नाम संकीर्तनं यस्य सर्वपाप प्रणाशनं प्रणाम दुःख समनः तं नमामि हरिं परम योगेन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्वदष्टं जो विष्णुराधम अमुमुचत् भवे भवे यदा भक्तिः भातयस्तव जायते तथा कुरुष्व देवेश नादस्त्वं न यद प्रभो नाम संकीर्तनं यस्य सर्वपाप प्रणाशनं प्रणाम दुःख शमनः तं नमामि हरिं परम इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रं पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशाध्यायः इति द्वादशस्कन्धः समाप्तः सम्पूर्ण अयं ग्रन्थः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रं पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशाध्यायः इति द्वादशस्कन्धः समाप्तः सम्पूर्ण अयं ग्रन्थः यदि वस्तु गोविन्द दुःखमेव समर्पये तेन तदङ्घ्रि कमले रतिमे यश्च शाश्वतीं श्री हरे नमः शर्म गोपिका जन गोविंद गोविंद जय जानकांत जय जय राम राम तमत्पदं बालकम् अम्बुजक्षणं चतुर्भुजं संगकदायुधायुधं श्रीवत्स लक्ष्मण रमसोस्तुभं पीताम्बरं सान्द्रपयोधसौभगम् तमत्पदं बालकम् अम्बुजक्षणं चतुर्भुजं संगकदायुधायुधं श्रीवत्स लक्ष्मण गलसोपि कौस्तुभं पीताम्बरं सान्द्रपयोधसौभगम् पश्चात बड़ी नले शरीर वचन श्रीमद्भागवते प्रथम स्कंदे प्रथम अध्याय जन्मात्यस्य यदो अन्वयाति तरश्च अत्यश विज्ञ स्मरार्थे तेने ब्रह्म हृदय आदि कवि मुख्यन्ति यत्सूर्यः तेजोवारि मृतां यदा विनिमयः यत्र सुल्काम् अमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि तमत्पदं बालकम् अम्बुजक्षणं चतुर्भुजं संगकदायुधायुधं श्रीवत्स लक्ष्मण कलसोपि कौस्तुभं पीताम्बरं सान्द्रपयोधसौभगं महार्क वैदुर्य किरीटकुण्डल त्विषा परिष्वक्त सहस्रकुण्डलम् उत्तम काञ्चङ्गद कङ्गणादिभिः विरोचमाणं वसुदेव ऐक्षते स विस्मयत्पुल्ल विलोचन हरिं सुदं विलोक्याणकतुन्दिभिस्तदा कृष्णावतार उत्सव सम्भ्रमस्पृशन् उदात्विजप्य आयुधमाप्लुतो गवामे आदिनमस्तोदवदार्य पुरुषं पदं नताङ्गः परं नताङ्गः कृतिः कृताञ्जलिः सुरोचिषा भारतसूदिका गृहं विरोचयन्तं गद्भिः प्रभाविते श्री हरे नमः शर्म गोपिका जन गोविंद गोविंद जय जानकांत स्मरण जय जय राम राम हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण कृष्ण हरे राम राम हरे श्री हरिनाम संगीतम की जय श्री रामनाम संगीतम की जय सीतापते राम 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 इतड़ बाहुदम पूर्ति अड़ियदे शब्द मुड़पड़ी बाहुदम पूर्ति अड़ियदे राम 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 सीतापदे राम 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 स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण मह्यं महिषः वो ब्राह्मणेभ्यः समस्त नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षद पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं शोभरहितो ब्राह्मणः सन्तु निर्भयः अपुत्रः पुत्रिणः
संतुपुत्रेण संतुपौत्रेण हातनः सतनः सन्तु जीवन्तु शरदां शतं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायण इति समर्पयामि। सर्व श्रीरामार्पणमस्तु, श्री कृष्णार्पणमस्तु, सर्व श्रीरामार्पणमस्तु। राम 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 राम। श्री राम संकीर्तन की जय जय, सर्व साधु की जय। राम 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 राम। श्री हरे नमः शिव हरे नमः गोपिका अर्जुन स्मरण गोविंद गोविंद जय जानिका स्मरण जय जय राम राम। हर नम पार्वती पदे हर महादेव सिद्धिविनायक स्वामी की जय, आंजनेय स्वामी की जय, सद्गुरु महाराज की जय, सर्वसाध मुनि की जय। राम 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 राम। நல்லபடியா மங்களகரமாக இந்த பாகவதம் பூர்த்தி அடைந்தது. எல்லாரும் சகல சேமங்களும் சகல சந்தோஷங்களும் எல்லாம் இந்த பாகவதம் படிச்சு அனுபவிக்கிட்டோம். ராமராம பாகவத்தில் எல்லாருக்கும் பக்தி உண்டாகணும். பகவானத்துல பிரார்த்தனை பண்ணிப்போம். ராம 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 ராம. மீண்டும் மீண்டும் பாகவதம் பாராயணம் பண்ற பாக்கியத்தை பகவான் கொடுக்கணும்னு பிரார்த்தனை வச்சுட்டு பூர்த்தி பண்ணிக்கலாம். ராம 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 ராம. ஸ்ரீராம சங்கரன் கி ஜெய், ஆஞ்சநேய சுவாமி கி ஜெய். ராம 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 ராம. श्रीमद भागवत भगवान की जय, राधे कृष्ण भगवान की जय, सर्व साधु की जय। सीधा राम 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 राम। आंजनेय स्वामी की जय, सर्व साधु की जय, सर्व साधु की जय, आंजनेय स्वामी की जय। राम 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 राम।